श्री गुरुभ्यो नमः। माला सुधा कुंभ विबोध मुद्रा विद्या विराजत करवारिजाताम् अपार कारुण्य सुधाम्बुराशिं श्री शारदाम्बां प्रणतोऽस्मि नित्यं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। केंद्रीय संस्कृत विश्वविद्यालय द्वारा शृंगेरी स्थे श्री राजीव गांधी परिसरे भारतीय दर्शनाध्ययनानुसंधान केंद्र द्वारा संचाल्यमानायां दिनत्रयव्यापिन्यां दर्शनेषु प्रत्यक्षप्रमाणविमर्शः इत्यस्मिन् विषये संचाल्यमानायां दिनत्रयव्यापिन्यां संगोष्ठ्यां वयमिदानीं तृतीये दिने प्रथमे सत्रे वर्तामहे। अस्मिन् सत्रे मीमांसा विभागप्राध्यापकाः श्री वेंकटेश ताताचार्याः एवं श्री वासुदेवन महोदयाः एवं राघवेंद्र पी आरुळ्ळि महोदयाः एवं हरिहरन् महोदयाश्च पत्रं प्रस्तुवन्ति। तानहं सम्प्रार्थये मञ्चमागत्य उपविशन्तु इति। कार्यक्रमस्य निर्विघ्नपरिसमाप्त्यर्थं वेदघोषम् आचरति आयुष्मान् श्रीवत्साङ्कः। हरिः ओम्। एष गोसवः शत्रिगुंश उक्थ्यो बृहत्सामा पवमाने कन्वरथन्तरं भवति यो विवाजपेयः ससम्रात्सवः यो राजसूयः सवरुणसवः प्रजापतिस्वारा आज्यं परमेष्ठी स्वारा आज्यं गौरेव गौरिव भवति य एतेन यजते यवुचैनमेवं वेद उभे बृहद्रथन्तरे भवतः तद्धि स्वारा आज्यम् अयुतं दक्षिणा तद्धि स्वारा आज्यं प्रतिधुषाभिषिञ्चति तद्धि स्वारा आज्यम् अनुद्धते वेद्यि दक्षिणत आहवनीयस्य बृहतस्तोत्रं प्रत्यभिषिञ्चति इयं वावरथन्तरम् असौ बृहत् अनयोरेवीनमनन्तर्हितमभिषिञ्चति पशुस्तोमो वा एषः तेन गोसवः शत्रिगुंशत्सर्वः रेवज्जातः सहसा वृद्धः क्षत्राणां क्षत्रभृत्तमो वयोधाः महान्महित्वेतस्तभानः क्षत्रे राष्ट्रे चागृही प्रजापतेस्त्वा परमेष्ठिनः स्वारा आज्येनाभिषिञ्चामीत्याह स्वारा आज्यमेवैनं गमयति। हरिः ओम्। आयुष्मते श्रीवत्साङ्काय धन्यवादाः। दर्शनेषु प्रत्यक्षप्रमाणविमर्शः इत्यमुं विषयम् आधारीकृत्य प्रचाल्यमानायां दिनत्रयव्यापिन्यां संगोष्ठ्यां वयमिदानीं नवमे सत्रे तृतीये दिने अन्तिमे दिने प्रथमे सत्रे वर्तामहे। अस्मिन् च सत्रे आध्यक्ष्यं वहन्ति परिसरस्य अस्य मीमांसा विद्याशाखायाः सहप्राध्यापकाः आचार्याः श्री वेंकटेश ताताचार्यवर्याः। तानहं प्रणतिपुरस्सरं स्वागतं व्याहरामि। तेभ्यः पुष्पं प्रदाय स्वागतीकुर्वन्तु इति आचार्यान् नवीनहोळ्ळ महोदयान् सम्प्रार्थये। एवमेव सत्रेऽस्मिन् उपस्थिताः सन्ति अभ्यागताः
डाक्टर् वासुदेवन् महोदयाः अस्माकम् आह्वानम् उर्रीकृत्य आगताः चेन्नै मद्रास् विश्वविद्यालयतः समागताः सन्ति। इमे च आचार्याः मैलापुर कलाशालातः समागताः सन्ति। इमे च न्यायवेदान्तादिषु कृतभूरिपरिश्रमाः सन्ति। इमे च आचार्याः अत्र अद्य समागताः सन्ति। तानपि स्वागतीकुर्वन्तु इति आचार्यान् सम्प्रार्थये। एवं मैलापुरतः एव समागताः सन्ति मीमांसानिष्णाताः डाक्टर् हरिहरन् महोदयाः। तानपि स्वागतीकुर्वन्तु इति सम्प्रार्थये। एवं अस्माकं परिसरस्य न्यायविभागस्य प्राध्यापकाः डाक्टर् राघवेन्द्र पी आरोळि महोदयाः। तानपि स्वागतीकुर्वन्तु इति प्रार्थये। इदानीं साक्षात् विषयप्रस्तावः। तत्र आदौ डाक्टर् वासुदेवन् महोदयान् सम्प्रार्थये स्वविषयं तत्र उपस्थापयन्तु इति। प्रायः अर्धघण्टात्मकः कालः अधिकाधिकम्। चत्वारः स्मः। अस्तु, श्रीगुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। ओं नमः सर्वभूतानि विष्टभ्य परितिष्ठते अखण्डानन्दबोधाय पूर्णाय परमात्मने। अस्मिन् सुदिने अत्र समवेताः गुरुकल्पाः नवीनहोळ्ळमहोदयाः आचार्याः, अध्यक्षपदम् अलङ्कुर्वाणाः ताताचार्यमहोदयाः, अन्ये च सुहृद्वराः, नानाविद्याशाखासु अहर्निशं पाठयन्तः अध्यापकाः, शास्त्रार्थश्रवणलिप्सया समागताः छात्राश्च। दर्शनेषु प्रत्यक्षप्रमाणविमर्शः इत्यस्मिन् विषये यं कञ्चित् विषयम् अधिकृत्य किञ्चित् वक्तुम् उत्सहे तार्किकन्यायविद्याशाखापक्षतः आह्वानमिति कृत्वा न्यायशास्त्रे प्रत्यक्षं द्विधा विभक्तं, लौकिकसन्निकर्षजन्यम् अलौकिकसन्निकर्षजन्यं द्विधा विभक्तं। तत्र अलौकिकसन्निकर्षास्तु त्रयः प्रसिद्धाः मुक्तावल्यादिग्रन्थेषु अस्माभिः पठ्यमानाः सन्ति। तत्र च प्रथमः अलौकिकसन्निकर्षः सामान्यलक्षणाप्रत्यासत्तिः इत्युच्यते। सामान्यलक्षणाप्रत्यासत्तिविषये यत्किञ्चित् अत्र उपस्थापयितुम् उत्सहे तत्र खण्डनमपि स्यात्, मण्डनमपि स्यात्, सर्वं स्यात्। यथा सामान्यलक्षणाप्रत्यासत्ते स्वीकारः नैयायिकैः किमर्थं कृतः इत्यस्मिन् विषये विवादो नास्ति। तत् प्रसिद्धमेव अस्ति, प्राकरणिकग्रन्थेषु एव प्रसिद्धमस्ति। यथा अयं धूमः इति धूमत्वेन रूपेण सन्निकृष्टधूमविषयकप्रत्यक्षं सम्पद्य अनन्तरं यदा धूमसामान्यविषयकप्रत्यक्षं धूमत्वेन सकलधूमानां, वह्नित्वेन सकलवह्नीनां, व्याप्तित्वेन सकलव्याप्तीनां च प्रत्यक्षम् अस्माकं व्याप्तिग्रहणकाले एव अपेक्षितमस्ति। अन्यथा महानसात् व्याप्तिं गृहीत्वा यदा पर्वतं प्रति गच्छति पुरुषः, तर्हि तत्र पर्वतीयधूमे व्याप्तेः एतावता अग्रहणात् पुनः स्मर्तुमशक्यत्वात् व्याप्तिस्मरणरूपं कारणम् अनुमितिं प्रति दुर्घटम् इति कृत्वा अनुमित्युत्पत्त्यर्थं सामान्यलक्षणाप्रत्यासत्य सकलधूमानां, सकलवह्नीनां, सकलव्याप्तीनां च प्रत्यक्षं तदैव सम्पद्य विरतव्यं। तथा च पर्वतो धूमवान् इत्याकारकसन्निकर्षे प्रत्यक्षपक्षधर्मताज्ञाने जाते पुनः धूमविषयकं धूमत्वेन रूपेण गृहीता अथवा पर्वतीयधूमेपि गृहीता व्याप्तिः स्मर्तुं शक्यते तेन पुरुषेण। ततश्च वह्निव्याप्य धूमवान् पर्वतः इत्याकारक परामर्शे सम्पन्ने पर्वतो वह्निमान् इत्यनुमितिर्भवति इत्यायमंशस्तु सिद्धः। सामानाधिकरण्यं तु भिन्नं भिन्नमिति कृत्वा प्रत्यक्षं न मास्तु इति। एका व्याप्तिः इति पक्षे मास्तु। व्याप्तिस्तु यदि अननुगता सामानाधिकरण्यं प्रतिव्यक्ति भिद्यते तर्हि व्याप्तित्वेन सकलव्याप्तीनां निरूपकभेदेन भिन्नं भिद्यते भिन्नं इति। समानाधिकरणयोः व्याप्तिः व्याप्तिभेदः स्मृतवान् यथा तु अन्यथा एका एव वस्तु।
अग्रे व्याप्यव्यापकभावः एक एव सम्भवति इत्यतः अवच्छेदकधर्मस्य इत्याह अतः व्याप्ति तथा च अयं धूमः इत्याकारक लौकिकसन्निकर्षजन्यज्ञाने सम्पन्ने प्रत्यक्षे सम्पन्ने तत्र यत् सामान्य प्रत्यासक्तिः धूमत्वरूपा प्रत्यासक्तिः तं धूमत्वरूपप्रत्यासक्तिं ताम् आदाय सकलधूमविषयकं प्रत्यक्षं तदानीमेव सम्पादनीयमस्ति। तत्र च यावद्धूमाः यावन्तो धूमव्यक्तयः सन्ति लोके ते सर्वेपि धूमव्यक्तयः ताः सर्वाः अपि धूमव्यक्तयः साक्षात्कृताः भविष्यन्ति इत्यभिप्रायः अस्ति। तथा च अयं धूमः इत्याकारक चक्षुसंयुक्तविशेष्यक चाक्षुषादिप्रकारीभूतघटत्वं सामान्यप्रत्यासक्तिः कारणं। चक्षुसंयुक्तः यः धूमः तद्विशेष्यकं यत् चाक्षुषम् अयं धूमः घटः चेत् अयं घटः इत्याकारकं चाक्षुषं तादृशचाक्षुषप्रकारीभूतं यद् घटत्वं सामान्यप्रत्यासक्तिः सामान्यरूपा प्रत्यासक्तिः घटत्वमेव प्रत्यासक्तिः इति मते। तादृशप्रत्यासक्तिः घटत्वरूपा प्रत्यासक्तिः घटत्वत्वेन रूपेण कारणं कीदृशज्ञानं प्रति कारणम् इत्युक्ते घटत्वादिप्रकारक यावद्घटविशेषिक चाक्षुषत्वावच्छिन्नं प्रति कारणं। तथा च कार्यकारणभावः इत्थं सम्पन्नः यत् घटत्वादिप्रकारक यावद्घटविशेष्यक चाक्षुषत्वावच्छिन्नं प्रति घटसंयुक्त चक्षुसंयुक्त घटविशेष्यक चाक्षुषादिप्रकारीभूतघटत्वं कारणम् इति कार्यकारणभावः इदानीं सम्पन्नः। अस्मिन् कार्यकारणभावे किञ्चित् दलकृत्यानि यदा पर्यालोच्यन्ते तत्र घटत्वं खलु कारणम् उक्तं घटान्तर्भावेण समानाधिकरण्ये वक्तव्ये कार्यकारणयोः घटत्वं यदा कारणं भवति तदानीं समवायसम्बन्धः कारणतावच्छेदकसम्बन्धः विशेष्यतासम्बन्धः कार्यतावच्छेदकसम्बन्धः इति स्थितं। यथा ज्ञानं घटविशेष्यकं ज्ञानं विशेषतासम्बन्धेन घटे अस्ति इति कारणतावच्छेदकसम्बन्धः कार्यतावच्छेदकसम्बन्धश्च निष्कृष्टः सञ्जातः। इदानीं यद्येवं कार्यकारणभावः परिष्क्रियते तर्हि चक्षुसंयुक्त घटविशेष्यक घटत्वप्रकारक चाक्षुषस्थले अयं घटः इत्याकारक चाक्षुषस्थले चक्षुसंयुक्त घटविशेष्यक घटत्वप्रकारक चाक्षुषस्थले यदा घटत्वभानप्रतिबन्धक दोषोऽस्ति तदानीमपि यावद् घटविशेषिक प्रत्यक्षं स्यात्। यतः कार्यकारणभावः अस्माभिः तथैव परिष्कृतः यथा घटत्वादिप्रकारक यावद् घटविशेषिक चाक्षुषं प्रति चक्षुसंयुक्तविशेष्यक चाक्षुषप्रकारीभूत घटत्वं कारणम् इति कार्यकारणभावे परिष्कृत्य स्थापिते चक्षुसंयुक्त घटविशेष्यक घटत्वप्रकारक चाक्षुषस्थलेपि यत्र घटत्वभानप्रतिबन्धक दोषोऽस्ति तत्र अपि घटत्वप्रकारक यावद् घटविशेष्यक कार्यं स्यात् इत्यापादनं कर्तुं शक्यते। घटत्वं समवायेन अस्ति। घटत्वभानप्रतिबन्धक दोषकाले कथम् अग्रिमक्षणे घटत्वप्रकारक ज्ञानं स्यात्? नैव भवति किन्तु स्यात् कारणमस्ति यत्किञ्चित् घटत्वभाने प्रतिबन्धक दोषः अननुगतः दूरत्वादि यत्कश्चित् दोषः तर्हि घटत्वभानप्रतिबन्धक दोषः अस्ति कारणं च अस्ति सामालक्षणप्रत्यासक्तिजन्यज्ञानं प्रति कारणीभूतं यत् तादृशघटत्वं तदपि अस्ति इत्यस्याम् अवस्थायाम् अग्रिमक्षणे अयं घटः एते घटाः नाम घटाः इत्येवं रूपेण सामालक्षणप्रत्यासक्तिजन्यं कार्यं स्यात् इत्यापादने कृते एतत्तु वारणीयम् अस्माभिः। वारणार्थं कः परिश्रमः कर्तव्यः इत्युक्ते तत्र कार्यकारणभावे एव चक्षुसंयुक्तम् इति पदेन केवलं चक्षुसंयोगमात्रं न विवक्ष्यते किन्तु चाक्षुषप्रत्यक्षं प्रति कारणीभूता या सामग्री सा विवक्षणीया। यदि च इत्थं विवक्ष्यते तर्हि चाक्षुषप्रत्यक्षं प्रति कारणीभूता या सामग्री सा तु दोषाभावघटिता सामग्री इति कृत्वा घटत्वभानप्रतिबन्धक दोषसत्त्वे सति तादृशसामग्र्याः एव अभावात् वारणं कर्तुं शक्यते। तथा च चक्षुसंयुक्त इति पदेन चक्षुस्सामग्री विवक्षणीया इति तु चाक्षुषज्ञानं प्रति कारणीभूता या सामग्री सा विवक्षणीया इत्यवगम्यते। तथा च चक्षुसंयुक्तपदेन चाक्षुषसामग्री विशिष्ट घटः इति वक्तव्यम्। एवमपि तत्र कार्यतावच्छेदककुक्षौ घटत्वप्रकारक यावद् घटविशेषिक चाक्षुषत्वावच्छिन्नं प्रति इत्युक्तं यत्किञ्चित् घटविषयकज्ञानोत्पत्त्येव चारितार्थवारणार्थं यावद् घट इति यावत् विशेषणं घटे दत्तं यावद् घटविशेषिक प्रत्यक्षत्वावच्छिन्नं प्रति कार्यतावच्छेदकुक्षौ यावत्वनिवेशः इत्युक्तं।
इतः परं कार्यतावच्छेदककोटौ घटत्व प्रकारकत्वं किमर्थं निवेशितम् इति शङ्कायाम् अयं घटः इत्याकारक चाक्षुष प्रत्यक्षकाले लौकिक सन्निकर्षजन्य कारणीभूत चाक्षुष प्रत्यक्षकालेपि द्रव्यत्व प्रकारेण यावत् घट विशेषक प्रत्यक्षवारणार्थं घटत्व प्रकारकत्वमपि कार्यतावच्छेदक उक्षौ निवेशितम् इति तु सुलभोऽयं ग्रन्थः। अग्रे यदि पश्यामः यदि च एकस्यां कस्याञ्चित् घटव्यक्तेः भानम् इत्येतावता चारितार्थ्यं यदि स्यात् तद्वारणार्थं यावत्त्वं निवेशितम् इत्युक्तम् एतावता। किन्तु यस्यां कस्याञ्चित् घटव्यक्तेः भानम् इति तु न युज्यते, यतः विनिगमनाविरहात् कस्याः घटव्यक्तेः भानम् इति तु विनिगमनाविरहात् निर्णेतुम् अशक्यत्वात् सर्वेषामपि घटव्यक्तीनां भानं भवति। नाम घटत्वाश्रयस्य यस्य कस्यचित् घटस्य इति वक्तुं न शक्यते, सा घटव्यक्तिः का इति निर्णेतुम् अशक्यत्वात् सर्वासामपि घटव्यक्तीनां भानम् औत्सर्गिकं भवत्येव इति यदि विचार्यते तर्हि यावत्त्वं कार्यतावच्छेदक कुक्षौ न निवेश्यताम्। तथा च घटत्वप्रकारक घटविशेष्यक चाक्षुषत्वावच्छिन्नं प्रति इदानीं तावदेव निवेश्यते, अग्रे परिष्कर्तव्यम् अस्ति इति कृत्वा चाक्षुषत्वावच्छिन्नं प्रति एतादृशघटत्वं कारणम् इति कार्यकारणभावः इदानीं पर्यवसितः, यावत्त्वं त्यक्तमपि अस्ति। यद्येवं स्यात् तर्हि निर्विकल्पकोत्तरम् उत्पद्यमानः अयं घटः इत्याकारक लौकिक प्रत्यक्षे व्यभिचारः, निर्विकल्पकोत्तरं जायमानः यः अयं घटः इत्याकारक सविकल्पक प्रत्यक्षं यद् जायते तत्र तु इदं कार्यतावच्छेदकं वर्तते। घटत्वप्रकारक घटविशेषिक प्रत्यक्षत्वम् इति कार्यतावच्छेदकं तु वर्तते, किन्तु कारणं नास्ति। कारणं कुतो नास्ति? चक्षुसंयुक्त घटविशेषिक चाक्षुषप्रकारीभूत घटत्वं नास्ति। चाक्षुषज्ञानस्य इदानीम् अनुत्पन्नत्वात् घटविशेषिकस्य पूर्वस्मिन् क्षणे इदानीं कार्यमित्यनेन तादृशविशेष्यतासम्बन्धेन ज्ञानमेव खलु, तच्च ज्ञानम् इदानीं सविकल्पकं जायते इति कृत्वा अग्रिमक्षणे प्राक्षणे सामग्री नास्ति। पूर्वस्मिन् क्षणे अयं घटः इति ज्ञानं नास्ति खलु, तदेव तदेव कथं समन्वयः क्रियते तर्हि? कुत्र? निर्विकल्पस्थले अयं घटः इति प्रथमं लौकिकसन्निकर्षजन्यं प्रत्यक्षमेकं स्यात् इत्यभिप्रायेण वयं कार्यकारणभावः पर्यवसायनीयः गत्यन्तराभावात्। तर्हि निर्विकल्पकोत्तरं जायमानं यद् अयं घटः इत्याकारक प्रत्यक्षम् एक लौकिकसन्निकर्षजन्यं प्रत्यक्षं, तादृशप्रत्यक्षं तु कार्यतावच्छेदक आक्रान्तं भवति, किन्तु कारणं तु नास्ति इति कृत्वा कारणाभावेपि कार्यसत्वात् व्यभिचारः प्रसक्तः। यावत्पदस्य अनिवेशे एव तदर्थमेव यावत्पदं मया पुनः पूर्वं त्यक्तं, तदपि तर्हि त्यज्यताम् इति। परन्तु इदानीं सामान्यलक्षणप्रत्यासत्य यत्र सकलघटविषयकज्ञानं भवति, सकलघटविषयकज्ञानमेव भवति, किन्तु यावत्त्वं कार्यतावच्छेदकं न निवेश्यते इत्येव। अस्तु, तदानीम् इदं कारणमस्ति वा? तदानीं कारणमस्ति। अयं घटः इति चाक्षुषं प्रत्यक्षमेकं जायते खलु लौकिकसन्निकर्षजन्यं। तर्हि सामान्यलक्षणप्रत्यासत्य अयं घटविषयकज्ञानात् पूर्वम् अयं घटः इति एकं ज्ञानं जायते, ज्ञानं जायते ततः परमेव तथैव तत्र गृहीतं घटत्वं सर्वान् घटान् आश्रयति, किन्तु यत्र विषयतासम्बन्धेन कार्यकारणभावं कथयामः तत्र पूर्वस्मिन् क्षणे विशेष्यता नास्ति इति कृत्वा व्यभिचारः आपाद्यते वा? यत् पश्यन्तु कारणं किमस्ति, पश्यन्तु कारणं किमस्ति? चक्षुसंयुक्त घटविशेष्यक चाक्षुषप्रकारीभूत घटत्वं तद् नास्ति, नास्ति खलु, तदन्यत् नास्ति। यदि प्रकारत्वं त्यज्यते तर्हि दोषान्तरमपि भवति। घटत्वविषयकप्रत्यक्षेणापि सामालक्षणप्रत्यासजन्यं कार्यं स्यात्, घटत्वविशेषकप्रत्यक्षेणापि स्यात्। घटत्वविशेषकम् इदं घटत्वम् इत्याकारक प्रत्यक्षं, ततः परं घटाः इत्येवं रूपेण सामालक्षणप्रत्यासत्तिजन्यं कार्यं वारणीयमस्ति। तदर्थं किं घटत्वं प्रकारत्वेन प्रकारीभूतघटत्वेन रूपेण घटत्वम् इति वक्तव्यमेव गत्यन्तराभावात्। अतः इदानीम् अस्मिन् स्थले व्यभिचारस्तु प्रसक्तः। व्यभिचारवारणार्थं किं कुर्मः इत्युक्ते लौकिकान्यत्वमेव निवेशयामः। लौकिकान्यत्वे निवेशिते जायमानं ज्ञानं तु लौकिकसन्निकर्षजन्यम् अयं घटः इत्याकारकं सविकल्पकं ज्ञानं, तत्रैव खलु व्यभिचारः आपादितः। तच्च ज्ञानं लौकिकसन्निकर्षजन्यं भवति इति कृत्वा लौकिकान्यत्वं कार्यतावच्छेदक उक्षौ यदि निवेश्यते तर्हि सः दोषोऽपि वारयितुं शक्यते इत्येतावत् जातम्। अग्रे कारणतावच्छेदके
चाक्षुषप्रकारीभूतत्वेन किमर्थं घटत्वं विशेष्यते कारण तावच्छेदकं किम् आसीत् इत्युक्ते चक्षुसंयुक्त घट विशेष्यक चाक्षुष प्रकारीभूत घटत्वत्वेन घटत्वं कारणम् इत्यासीत् कार्यकारणभावः इत्थमासीत् तत्र प्रकारीभूतत्वम् अस्ति किन्तु चाक्षुषत्वं मास्तु प्राचीनपक्षे घटत्वं सामान्यलक्षणाप्रत्ययः अस्ति घटत्वम् इति चक्षुसंयुक्त घट विशेषक ज्ञानप्रकारीभूत घटत्वम् इत्येव अस्तु चाक्षुष इति मास्तु इति कृत्य ज्ञानत्वेन ज्ञानस्य प्रवेशः अस्तु चाक्षुषत्वेन निवेशो मास्तु इति चिन्त्यते कारण तावच्छेदके चाक्षुषादिप्रकारीभूते इति किमर्थं ज्ञानप्रकारीभूते इति विशेषणमस्तु इति शङ्कायां यद्येवं स्यात् पश्यामः मयापि इदानीमेव दृश्यते घटत्वप्रकारक चाक्षुषसामग्री समवधानकाले यदा घटत्वप्रकारक स्पार्शनं लौकिकप्रत्यक्षं जायते अर्थात् घटत्वप्रकारक चाक्षुषसामग्री समवधानमस्ति घटत्वप्रकारक चाक्षुषसामग्री समवधानमस्ति तत् किमर्थं चक्षुसंयुक्ते इति घटयितुं चक्षुसंयुक्ते इति घटयितुं घटत्वप्रकारक चाक्षुष सामग्री समवधानमस्ति किन्तु घटत्वप्रकारक स्पार्शनमस्ति इदानीं किमस्ति चक्षुसंयुक्तः यः घटः तद्विशेषिकं यत् ज्ञानम् इत्यनेन स्पार्शनं गृह्यते तत्प्रकारीभूतं घटत्वम् अत्र अस्ति इति कृत्वा अग्रिमक्षणे घटाः इत्येवं रूपेण चाक्षुषम् अलौकिकप्रत्यक्षं स्यात् तन्नेष्यते चाक्षुषम् अलौकिकप्रत्यक्षं यदि अपेक्षते तर्हि घटत्वविषयक चाक्षुषमेव अपेक्षते तदानीमेव चाक्षुष अलौकिकप्रत्यक्षं भवति घटत्वविषयक घटत्वप्रकारक स्पार्शनेन सकलघटविषयक चाक्षुषं तु न जायते अतः चक्षुसंयुक्ते इति विशेषणं तु अस्ति तदर्थमेव सामग्री समवधानकाले इत्युक्तम् घटत्वविषयक चाक्षुष सामग्री समवधानमस्ति तेन किं जातं जातं अग्रे अत्र घटत्वत्वेन घटत्वम् इत्युक्तं खलु घटत्वत्वेन सविकल्पके घटत्वत्वेन तु घटत्वं वस्तुतो घटत्वत्वेन तावदेव ज्ञाने विशेषणत्वं न विवक्षितुं शक्यते स्वरूपदेव तर्हि घटत्व इदानीं स्थलं किमासीत् घटत्वप्रकारक चाक्षुष सामग्री समवधानमस्ति तदानीं चक्षुसंयुक्तत्वं घटे भवति तद्विशेषक ज्ञानम् इत्यनेन घटत्वविषयकं स्पार्शनं गृह्यते तत्प्रकारीभूतं घटत्वमस्ति कारणमिति कृत्वा घटाः इत्येवं रूपेण चाक्षुषं ज्ञानं स्यात् तद्वारणार्थं चाक्षुषत्वेन रूपेण चाक्षुषं निवेशनीयम् इत्येवं जातम् अग्रे यदि किमर्थम् इत्थं निवेश्यते अर्थात् चक्षुसंयुक्तविशेष्यक घटत्व चक्षुसंयुक्तविशेष्यक चाक्षुष प्रकारीभूत घटत्वत्वेन रूपेण घटत्वम् इति गुरुभूतः निवेशः मास्तु किं निवेश्यताम् चाक्षुष प्रकारीभूत चाक्षुष सामग्री विशिष्टवृत्ति घटत्वं सर्वम् आगतमत्र चाक्षुष प्रकारीभूतं यत् चक्षुः सामग्री विशिष्ट घटवृत्ति घटत्वम् इत्येव निवेश्यतां कारणं तत्त्वेन रूपेण घटत्वस्य कारणत्वं चाक्षुष प्रकारीभूत इत्यनेन द्वितीयः पूर्वं कारणतावच्छेदक कुक्षौ यद् द्वितीयतया विशेषतया निर्दिष्टं तदागतं चाक्षुष सामग्री विशिष्ट इत्यनेन चक्षुसंयुक्तत्वमपि आगतं घटे तद्वृत्ति घटत्वत्वेन घटत्वस्य कारणत्वमस्तु इति यदि चिन्त्यते तदानीं किं भवति इत्युक्ते घटत्वप्रकारक चाक्षुष सामग्री समवधानम् अस्ति तस्याम् अवस्थायां किञ्चित् दोषः आपाद्यते घटत्वप्रकारक चाक्षुष सामग्री समवधानम् अस्ति पटं दृष्ट्वा घटः इति भ्रमो जातः कस्यचित् पुरुषस्य पटं दृष्ट्वा अयं घटः इत्याकारक भ्रमो जातः तर्हि चाक्षुष सामग्री समवधानं घटत्वप्रकारक चाक्षुष सामग्री समवधानकालीनं पटविशेषिक घटत्वप्रकारक प्रत्यक्षं तस्याम् अवस्थायां यावत् घटविषयकभानम् इष्टं तार्किकस्य पटः घटत्वेन गृहीतश्चेदपि घटत्वरूपं सामान्यं यस्मात् गृहीतमस्ति तर्हि प्रकारीभूतं घटत्वं गृहीतमिति कृत्वा तदाश्रयीभूत सकलघटविषयकम् अलौकिकप्रत्यक्षं तार्किकस्य इष्टं किन्तु न स्यात् सत्यं खलु इष्टमेव किन्तु न स्यात् कुतः इत्युक्ते चाक्षुषप्रकारीभूत चक्षुसामग्री विशिष्टं किम् इत्युक्ते पटैव सन्निकृष्टः पटं दृष्ट्वा खलु घटत्वेन भ्रान्तः तद्वृत्ति घटत्वं नास्ति चाक्षुषसामग्री विशिष्टं तु पटः नाम चक्षुसन्निकृष्टम् इत्यर्थः तद्वृत्ति घटत्वं नास्ति पटे घटत्वस्य अभावः अतः कथं निवेशनीयम् इत्युक्ते अस्माभिः पूर्वोक्तरीत्या निवेशनीयं यत् चक्षुसंयुक्त
विशेष्यक चाक्षुषादिप्रकारीभूत घटत्वेन इति प्रकृतस्थले पटविशेषिकं ज्ञानं जायते न तु घटविशेषिकं चक्षुसंयुक्त विशेष्यक चाक्षुषप्रकारीभूत घटत्वेन रूपेण घटत्वं कारणम् इत्युक्ते पूर्वोक्तः दोषः नास्ति इत्येव अपेक्षते विशेष्यस्य प्रत्यक्षम् अपेक्षते इति यावत् इत्येवं रूपेण कार्यकारणभावे कश्चित् परिष्कारस्तु कृतः इदं तु कस्मिन् पक्षे प्राचीनमते इदं यदा घटत्वमेव प्रत्यासत्तिः इति मते एतावता परिष्कारः कृतः नव्यपक्षेपि कर्तव्यं घटत्वज्ञानं कारणम् इति पक्षेपि कर्तव्यं तत्र कार्यकारणभावः इत्थम् आलोचनीयः वर्तते घटत्वप्रकारक घटनिष्ठ लौकिकान्य मुख्यविशेषताशाली चाक्षुषत्वावच्छिन्नं प्रति घटत्वप्रकारक घटनिष्ठा या लौकिकान्य मुख्यविशेषता तादृश विशेषताशाली चाक्षुषत्वावच्छिन्नं प्रति चाक्षुष सामग्री विशिष्ट विशेष्यक घटत्वप्रकारकं चाक्षुषं हेतुः इति यदि कार्यकारणभावः परिष्क्रियते समवायघटित सामानाधिकरण्य सम्बन्धेन आत्मान्तर्भावेण कार्यकारणभावे च पर्यवसिते नव्यमते सुस्थं भवति इत्येतावत् निरूपितम् अग्रे किञ्चित् दशनिमेषः अस्ति खलु अग्रे तार्किकस्य सामान्यलक्षणाप्रत्यास्ते स्वीकारे बीजम् अस्माभिः पूर्वम् उक्तमासीत् यत् घट धूमत्वेन रूपेण सकलधूमानां प्रत्यक्षं वह्नित्वेन रूपेण सकलवह्नीनां प्रत्यक्षं व्याप्तित्वेन रूपेण सकलव्याप्तीनां प्रत्यक्षं च तस्मिन् काले एव अपेक्षते इत्युक्तमासीत् व्याप्तित्वेन रूपेण सकलव्याप्तीनां प्रत्यक्षं च अपेक्षते इत्युक्तमासीत् अन्यथा तद्विषयकं स्मरणं कालान्तरे पर्वते धूमं दृष्ट्वा न स्यात् तथा पर्वतीयधूमे या व्याप्तिः सापि ग्राह्या पूर्वं तदानीमेव तस्य स्मरणं भवितुमर्हति ततश्च वह्निव्याप्यधूमवान् पर्वतः इति परामर्शः ततश्च पर्वतो वह्निमान् इत्यनुमितिः इत्येवं सिद्धम् अग्रे किञ्चित् विचार्यते एतदुपरि सिद्धिकारैः खण्डनं कृतमस्य सामान्यलक्षणाप्रत्यासत्य अनङ्गीकारेऽपि अनुमितिः उपपादयितुं शक्यते तथा हि यदि पर्वति महानसीय धूमत्वेन रूपेण व्याप्तिः तेन भवता पूर्वं गृहीता अस्ति तर्हि अस्माभिः वार्यते किन्तु महानसीय धूमत्वेन रूपेण व्याप्तिग्रहः तार्किकेणापि न उच्यते धूमत्वेन रूपेण महानसीय धूमे व्याप्तिग्रहः इत्येव खलु तार्किकेणापि उच्यते महानसीय धूमत्वेन रूपेण व्याप्तिग्रहः स्यात् तर्हि पर्वतीयधूमे पुनः व्याप्तिः न ग्रहीतुं शक्यते तेन महानसीय धूमाः एव तस्य उपस्थिताः भवन्ति न तु पर्वतीयधूमाः तदर्थं धूमत्वेन रूपेण गृहीता व्याप्तिः इत्येव तार्किकस्यापि अभिप्रायं पश्यामः यद्येवं अतएव सामान्यलक्षणं प्रत्यासत्तिः पश्यामः धूमत्वेन रूपेण सकलधूमविषयकं ज्ञानम् अपेक्षते इत्युक्तं खलु मास्तु यद्यपि महानसे तेन धूमत्वेन रूपेण महानस्य धूमे एव व्याप्तिः गृहीता वर्तते आस्ताम् अनन्तरं यदा सः पर्वतीयधूमं पश्यति तदानीं धूमत्वेन रूपेण गृहीतायाः व्याप्तेः स्मरणे को दोषः नास्ति गोपे कुतः इदानीं यदि एवं रीत्या उक्तं चेदपि पर्यवसानं तु तत्रैव खलु भवति कुतः इदानीं धूमत्वेन रूपेण अस्माभिः महानस्य धूमः न गृहीतः धूमत्वमवच्छिन्नः गृहीतः स सामान्यलक्षणप्रत्यास्ते न गृह्यते खलु कथं गृह्यते तर्हि धूमत्वावच्छिन्नः गृहीतः धूमत्वं गृहीतं सकलधूमविषयकप्रत्यक्षाभावेपि इदं पर्यवस्यति इत्युक्ते किं भवति तत्र व्याप्यतावच्छेदकं धूमत्वम् इति गृहीतम् अव्याप्यतावच्छेदकं धूमत्वं गृहीतं व्याप्यतावच्छेदकस्य धूमत्वस्य ज्ञानं कथं स्यात् धूमं ज्ञानं विना सामान्यलक्षणप्रत्यासत्या न धूमज्ञानं विना कथं स्यात् इति वक्तव्यं किल किं धूमज्ञानमस्ति धूमत्वेन रूपेण गृहीता या व्याप्तिः तर्हि व्याप्यतावच्छेदकत्वेन धूमत्वं दृष्टम् अस्य किम् अपेक्षते धूमत्वेन रूपेण गृहीतायाः व्याप्तेः कथञ्चित् स्मरणम् अपेक्षते तावदेव तदर्थं सामान्यलक्षणप्रत्यासत्तिः किमर्थः पार्वतीयधूमे यदा धूमं पश्यति सः धूमत्वं न स्मरति वा तर्हि एकसम्बन्धिज्ञानम् अपरिसम्बन्धिस्मारकमिति रूपेण गृहीता या व्याप्तिः सा तथैव स्मर्यताम् नापेक्षते धूमत्वं गृहीतं चेत् पर्याप्तं तदेव धूमत्वं कुतः गृहीतं सकलधूमव्यक्तिविषयकप्रत्यक्षाभावेऽपि तथा नास्ति इदानीं धूमत्वस्य ज्ञानमस्ति महानसादौ यदा व्याप्तिं गृह्णाति तथा धूमत्वमपि गृह्णाति सः धूमत्वस्य ज्ञानमस्ति धूमत्वं गृह्यते धूमत्वावच्छेदन व्याप्तिः गृहीता इदं च धूमत्वं व्याप्यतावच्छेदकमिति तेन ज्ञातव्यं किल गृहीतमेव धूमत्वेन रूपेण धूमे व्याप्तिः गृहीता इत्यस्य अर्थः व्याप्यतावच्छेदकत्वेन यदा धूमत्वस्य ग्रहः तदानीं तत्र व्याप्यतावच्छेदकत्वज्ञानार्थं धूमज्ञानम् अपेक्षते न वा यदि नास्ति धूमज्ञानं तर्हि धूमत्वं कुतः नास्ति धूमज्ञानं धूमत्वेन रूपेण गृहीतायाः धूमस्य प्रत्यक्षे सत्येव धूमस्य प्रत्यक्षमस्ति चेदपि केवलं महानसीय धूमे
यदि धूमत्वेन व्याप्तिं इदानीं- गृह्णाति इत्युच्यते तर्हि धूमत्वे व्याप्यतावच्छेदकत्वज्ञानं आ, न स्यात्। इदानीं तदेव महानसीयधूमवृत्तित्वेन धूमत्वं गृहीतम् अत्र सर्वेषां धूमानां ग्रहणं नास्ति, धूमत्वेन रूपेण महानसीयधूमस्य ग्रहणमस्ति, अस्ति तत्र व्याप्तिः गृह्यते। इयं व्याप्तिः एव तत्र उपकरोति वा? इयं व्याप्तिरेव उपकरोति। इदानीं तथैव महानसीयधूमवृत्तितया किञ्चित् धूमत्वं गृहीतं तर्हि यदा पूर्वं व्याप्तिज्ञानं भ्रमप्रमात्मकं साधारणमेव, भ्रमप्रमा साधारणमेव कारणं। सर्वदा व्याप्तिज्ञानं परमात्मकं भवेत् इति निर्बन्धः केनापि कर्तुं न शक्यते दार्शनिकेन। नास्ति नास्ति किञ्चित् इदानीं कीदृशं व्याप्तिज्ञानं भ्रमात्मकं प्रमात्मकं वा? भ्रमप्रमा साधारणं। साधारणं किमपि वा भवतु। प्रकृतस्थले किम् आचार्य, इति पृष्टे अत्र भ्रमात्मकं व्याप्तिज्ञानं कारणम्, अत्र परमात्मकं व्याप्तिज्ञानं कारणं कथं नियन्तुं शक्यते? तेन वयम् आशयः। केनापि नियन्तुं न शक्यते। नियन्त्रणादिकं न पृच्छामि। तस्य इदानीं किमस्ति? आकारं पश्यन्तु, धूमो वह्निव्याप्यः इति व्याप्तिज्ञानम् अस्ति चेत् अनुमितिर्भवति, तावदेव। एवं तत् सम्यक्, परन्तु तत् भ्रमात्मकं वा प्रमात्मकं वा इति विचारस्य अवसरो नास्ति। न पृष्टे सति उत्तरं न दास्यामि इति वा? बाधकज्ञानं यदि उपलभ्यते तर्हि भ्रमात्मकम् इति कालान्तरे निश्चीयताम्। यस्य च दुष्टं करणं यत्र मिथ्येति प्रत्ययः न तथा तत्रैव। नास्ति। इदानीं भ्रमप्रमास अपि च पूर्वं इत्यस्य कः अभिप्रायः? न्यायमतानुसारेण यदा उपपादिता इयं प्रत्यासत्तिः तदानीं व्याप्तयः अपि भिन्नाः इति उक्तम्। न व्याप्तयः भिन्नाः इत्येव गृहीतम्। परन्तु इदानीं तथा नोच्यते। इदानीम् एतैः यथा उपपादितं सत्यं तथा अनुवदामः, गृह्णीमः। व्याप्तयः भिन्नाः इति। तर्हि इदानीं प्रकृते महानसीयधूमे गृहीता व्याप्तिः अन्या, धूमत्वेन गृहीता व्याप्तिः एवं एवं त्वेन गृहीता व्याप्तिः अन्या। अन्या सा व्याप्तिः तत्र नैव उपकरिष्यति। पर्वते उपकरिष्यति, पर्वते नैव उपकरिष्यति, अवश्यम् उपकरिष्यति। भिन्ना व्याप्तिः खलु। तदेव भिन्नत्वेन न गृह्यते चेत् पर्याप्तम् इति वदामि। तदेव मया उपपाद्यमानमस्ति, तदेव मया उपपाद्यमानमस्ति। वेदान्तिनाम् अभिप्रायः स एव। पश्यन्तु वदामि। वस्तुतः व्याप्तिः नाना वा एका वा भवतु, तत्र अन्यत्। किन्तु मया किमुच्यते, धूमत्वेन रूपेण गृहीतायाः व्याप्तेः स्मरणं पर्वते धूमं प्रत्यक्षीकृत्य न भवति इत्यस्ति वा? न भवति इत्यस्ति वा? न, सा व्याप्तिः भ्रमो वा भवतु प्रमा वा भवतु, धूमत्वेन रूपेण महानसे गृहीता या व्याप्तिः सा पर्वतीय धूमे धूमत्वं यदा सः पश्यति तदानीं न स्मर्यते इत्यस्ति वा? स्मर्यते। जातं क्षणं यदि स्मर्यते तर्हि किं ज्ञानं जायते, किम् आकारकं ज्ञानं जायते? पर्याप्तं। धूमो वह्निव्याप्यः इति व्याप्तिज्ञानं जायते चेत् तद् विशेषणज्ञानत्वेन रूपेण वह्निव्याप्य धूमवान् पर्वतः इति पक्षधर्मदा परामर्शं न जनयति वा? जनयति। पर्वतो वह्निवान् इत्यनुमितिः भवति। इतोपि एकं स्टेप् गन्तव्यमस्ति, तद् मया आच्छाद्येव अत्रैव स्थीयते मया। अत एव अत्र यदा धूमत्वं व्याप्यतावच्छेदकमिति गृह्णाति तदानीं धूमज्ञानं विना व्याप्यतावच्छेदकत्वज्ञानं नैव भवितुमर्हति। धूमज्ञानमस्तु भोः, धूमज्ञानं यत्किञ्चित् धूमज्ञानमस्तु, यत्किञ्चित् धूमत्वेन धूमज्ञानं पर्याप्तं। महानसीय धूमज्ञानमेव। तदानीं महानसीयधूमत्वे व्याप्यतावच्छेदकं गृहीतं स्यात्। न, महानसीय धूमे महानसीयधूमः गृहीतः तत्त्वेन रूपेण न धूमत्वेन रूपेण इति तथैव उच्यमानमस्ति। तत्रैव पर्यवसानं तर्हि कुत्र? सामान्यलक्षणा मया नावगतं तत्र पर्यवसानम् इत्यस्य अभिप्रायः नावगम्यते मया। धूमत्वावच्छिन्ने वह्निव्याप्तिः गृहीता इति उक्तं भवति। धूमत्वावच्छिन्ने इत्युक्ते पर्वतीय धूमे गृह्यते वा मया? धूमत्वावच्छिन्ने वह्निव्याप्तिः गृहीता। मम न महान् भेदः अस्ति आचार्याः, महान् भेदः अस्ति। महानसे यदा मया व्याप्तिः गृह्यते मया पर्वतीय धूमो नाम कः इत्येव मया न ज्ञायते। सम्यक्। इदानीं तदेव उच्यते। इदानीम् अयमेव अभिप्रायः नैयायिकानामपि। धूमत्व तत्र भवद्भिः ज्ञायते, भवद्भिः पर्वतीय धूमः ज्ञायते। सामान्यलक्षणप्रत्यासत्या निखिलधूमानां प्रत्यक्षमिति कथयतां नैयायिकानाम् अयमेव अभिप्रायः। तेषां स्वरूपज्ञानं भवति इति न, धूमत्वावच्छिन्नस्य ज्ञानं भवति इत्येव। मम स्वरूपज्ञानं भवति इति न, प्रत्यक्षम् इत्युक्ते मया विकल्प्य दूष्यते। पर्वतीय धूम व्यक्तिः भवद्भिः प्रत्यक्षेण ज्ञायते न वा? न, तत्र अस्य उत्तरं उच्यताम्। इतोपि एकं वदामि। अत एव यदा अलौकिकसन्निकर्षवशात् प्रत्यक्षं जायते तदानीम् इमे धूमाः इति नोच्यते, प्रत्यक्षस्य आकारः एवं न उच्यते। धूमः इत्येव, धूमत्वावच्छिन्नः इत्येव उच्यते। धूमाः इत्युच्यते, धूमाः इत्युच्यते, धूमाः इत्येव उच्यतां नाम, किन्तु इमे इति मास्तु, इमे इति मास्तु, इमे इति मास्तु। धूमस्वरूपज्ञानं तु न भवति। एवं सम्यगेव, किन्तु महदन्तरम् इदमस्ति यत् ज्ञानम् एकाकारमेव नैयायिकानां वा वेदान्तिनां वा, सत्यं। परन्तु विषयः कः, सन्निकृष्टः धूमः उत
दूरस्थाः अपि धूमाः तथैव। इत्यत्र इत्यत्र किञ्चित् विवादः अस्ति। मम तु प्रत्ययः न जायमानः अस्ति। इदानीं अहं तस्मिन्नेव पक्षे मम न्यायविद्याशाखातः आह्वानमिति कृत्वा किं कर्तव्यम् इत्यपि न ज्ञायते। अस्तु, इदानीन्तनस्थितौ का स्थितिरस्ति? वह्निव्याप्य सङ्गमनं करणीयं। सङ्गमनं कुर्मः अग्रिमकोटिरे आगच्छति, कुर्मः। तर्हि इदानीन्तनस्थितौ किमस्ति? धूमत्वेन रूपेण महानसे गृहीताया व्याप्तिः सा पर्वते धूमत्वं यदा पश्यति तत् न स्मर्यते इति नास्ति। तथा च वह्निव्याप्यो धूमः इत्याकारकं ज्ञानं जायते। अस्माकं तु वेदान्तिनां परामर्शस्य अपि अपेक्षा नास्ति। परामर्श अभावेपि ज्ञानं जायते इति वदतां वेदान्तिनां कः दोषः आपादयितुं शक्यते अस्माकं पुरतः? न ज्ञानद्वयादेव ज्ञानं व्याप्तिस्मरणं पर्याप्तम्। अनुमितिर्भवतु, व्याप्तिज्ञानं तु अपेक्षते खलु। व्याप्तिज्ञानं वह्निव्याप्य धूमः इति स्मरणात्मकं व्याप्तिज्ञानम् इदानीम् उक्तरीत्या जायते। विचारस्तु तत्रैव अस्तु, भवतां प्रत्ययः न जायते इति भाति। पश्यामः। अस्तु, इदानीं धूमत्वेन रूपेण गृहीताया व्याप्तिः सा इदानीं पर्वते स्मर्तुं शक्यते। पर्वतीयधूमे धूमत्वं पश्यन् भवानपि स्मरति, अहमपि स्मरामि इत्यस्याम् अवस्थायां वह्निव्याप्यो धूमः इत्याकारकव्याप्तिज्ञाने सम्पन्ने तद् विशेषणज्ञानत्वेन रूपेण उपकृत्य वह्निव्याप्य धूमवान् पर्वतः इति परामर्शः अस्तु वा मास्तु वा अनुमितिस्तु भवति इत्येतावत् उपपाद्यते। इदानीं किं जातं? तार्किकेण वेदान्तिनाम् उपरि क्रियमाणं दूषणं मया इदानीम् उपस्थाप्यते। तत्र समापनीयमस्ति खलु? कथमस्ति? अनेन समापनीयं खलु? अस्तु, इदानीं किम् उक्तं स्यात्? वह्निव्याप्यो धूमः इत्याकारकं यत् ज्ञानं महानसे जातं तत् महानसीय धूमव्यक्तिविषयकम्। अग्रे पर्वते यदा इमामेव व्याप्तिं स्मरति तदानीं वह्निव्याप्यो धूमः इत्याकारकं ज्ञानं जायते। तदपि महानसीय धूमव्यक्तिविषयकमेव। यदा स्मरणात्मकत्वात् यदा अनुभूतं तदेव स्मर्तुं शक्यते। तर्हि महानसीय धूमव्यक्तिविषयकं स्मरणं पर्वतीयधूमं दृष्ट्वा तस्य जातमस्ति, चिन्ता नास्ति। किन्तु यदा परामर्शो जायते तदानीं परामर्शः कीदृशो जायते? वह्निव्याप्य धूमवान् अयं पर्वतः इति। तर्हि वह्निव्याप्य धूमवान् अयं पर्वतः इत्याकारकज्ञाने भासमानो धूमः पर्वतीयधूमः एव स्यात्। तर्हि वेदान्तिनापि कः कार्यकारणभावः विवक्षितः स्यादिति तार्किकेण ऊह्यते। कथम् ऊह्यते? तद्धर्मविशिष्टवैशिष्ट्यावगाहि प्रत्यक्षत्वावच्छिन्नं प्रति तद्धर्मप्रकारकं ज्ञानं कारणम् इति धर्मिविशेषम् अनिवेश्य कार्यकारणभावो वाच्यः। एवं खलु? अन्यथा वह्निव्याप्यो त्वावच्छिन्नं प्रति तद्धर्मप्रकारकं ज्ञानं कारणम् इति धर्मिविशेषम् अनिवेश्य कार्यकारणभावो वाच्यः। अन्यथा किं स्यात्? धर्मिविशेषे निवेशिते अयं कार्यकारणभावः न वेदान्तिना घटयितुं शक्यते। कुतः इत्युक्ते कारणीभूतज्ञाने महानसीयधूमव्यक्तिः विषयः, कार्यभूतज्ञाने परामर्शे पर्वतीयधूमव्यक्तिः विषयः इत्येवं क्लेशात् वेदान्तिना कार्यकारणभावः यदि निर्वाच्यः तर्हि धर्मिविशेषम् अनिवेश्य तद्धर्मविशिष्टवैशिष्ट्यावगाहि प्रत्यक्षत्वावच्छिन्नं प्रति तद्धर्मप्रकारकं ज्ञानं कारणम्। प्रकृते धूमत्वरूपधर्मः उभयत्र समानौ गृहीतः। धूमत्वविशिष्ट पर्वतीयधूमविशिष्ट पर्वतविशेषकप्रत्यक्षत्वावच्छिन्नं प्रति तद्धर्मः धूमत्वप्रकारकज्ञानं कारणम् इति कार्यकारणभावः वेदान्तिना अभिप्रेतः इति तार्किकेण ऊह्यते। यद्येवं कार्यकारणभावः अभिप्रेतः तर्हि दोषः आपाद्यते तार्किकेण। कः दोषः आपाद्यते इत्युक्ते यद्येवं स्यात् तर्हि नीलमुत्पलम् इति विशेषणज्ञान अभावेपि नीलो घटः इति विशेषणज्ञानात् नीलोत्पलवान् ह्रदः इति विशिष्टवैशिष्ट्यावगाहि ज्ञानं स्यात्। यदा धर्मविशेषस्य अन्तर्भावो न कृतः तर्हि नीलत्वप्रकारकं ज्ञानम् अस्ति चेत् पर्याप्तं। तर्हि नीलोत्पलवान् ह्रदः इत्याकारक नीलत्वरूप तद्धर्म विशिष्टवैशिष्ट्यावगाहि प्रत्यक्षत्वावच्छिन्नं प्रति नीलत्वरूप तद्धर्मप्रकारकज्ञानमेव कारणं। यद्येवं कारणं स्यात् तर्हि नीलो घटः इति ज्ञानमपि पर्याप्तं। नीलम् उत्पलम् इति ज्ञानं किमर्थम्? समापयामि वा? इतोपि एकः कोटिरस्ति अस्माकं पक्षे। वेदान्तिभिः किमुच्यते? अयं कार्यकारणभावः न विवक्षणीयः। वह्निव्याप्यो धूमः इत्याकारकव्याप्तिस्मरणे जाते इतोपि एकं व्याप्तिप्रत्यक्षात्मकं ज्ञानं जायते यत्र वह्निव्याप्यो अयं धूमः इति पर्वतीयधूमविषयकं प्रत्यक्षमेकं जायते। किमर्थम् इत्युक्ते तदानीमेव वह्निव्याप्यो धूमवान् अयं पर्वतः इति तद्धर्मि नियत कार्यकारणभावः परिवेशितः स्यात्। तथा हि यद्यपि वह्निव्याप्यः अयं धूमः इति पर्वतीयधूमव्यक्तौ भासमाना व्याप्तिः महानस्य व्याप्तिरेव। मया तदेव मध्ये आच्छादितमासीत्। वह्निव्याप्यः अयं धूमः इत्याकारक पर्वतीयधूमव्यक्तिविशेषकं ज्ञानं प्रत्यक्षात्मकं जायते।
तद् विशिष्टज्ञानं खलु। विशिष्टज्ञानस्य सामग्री का इति पृष्टे विशेषणज्ञानं, विशेष्येन्द्रियसन्निकर्षः, असंसर्ग अग्रहः। मीमांसकेन वेदान्तिना च तथैव ग्राह्यम्। विशेष्यज्ञानं, विशेष्येन्द्रियसन्निकर्षः, विशेषणज्ञानम्, असंसर्ग अग्रहः। प्रकृते विशेष्यं भवति पर्वतीयधूमः, तेन सह सन्निकर्षो वर्तते। विशेषणज्ञानं किम् इत्युक्ते वह्निव्याप्यो धूमः इति महानसीयधूमधर्मिकव्याप्तिज्ञानम्। इदं महानसीयधूमे गृहीता व्याप्तिरेव, तज्ज्ञानमेव इदानीं विशेषणज्ञानं। किन्तु अत्र तस्य संसर्गो नास्ति इति न गृह्यते, असंसर्ग अग्रहोऽस्ति। तर्हि महानसीयधूमे गृहीता व्याप्तिः वस्तुतः पर्वतीयधूमव्यक्तौ नास्ति, किन्तु महानसीयधूमे गृहीता एव व्याप्तिः यस्मात् असंसर्ग अग्रहो वर्तते तस्मात् पर्वतीयधूमे विशिष्टं ज्ञानं सम्पादयति इति कृत्वा विशेषणज्ञानं वह्निव्याप्यो धूमः इति स्मरणात्मकं ज्ञानं, विशेषेन्द्रियसन्निकर्ष असंसर्गाग्रहस्य अस्ति चेत् वह्निव्याप्यः अयं धूमः इत्याकारकं पर्वती भ्रमात्मकमेव, तदेव भ्रमात्मकमेव। यदि एतादृशं ज्ञानं जायते, पर्वतीयधूमव्यक्ति विशेष्यकव्याप्तिज्ञानं जायते, तस्मात् जायमानः परामर्शः कीदृशः स्यात्? वह्निव्याप्यधूमवान् अयं पर्वतः इति पर्वतीयधूमव्यक्तिविशेष्यक पर्वतीयधूमविषयकज्ञानात्, विशेषणज्ञानात् पर्वतीयधूमविषयक विशिष्टज्ञानं जायते इति कृत्वा तद्धर्मिनिवेशः अस्त्येव। अतः तद्धर्मिनिवेशो नास्ति इति कृत्वा यद्दूषणम् आपादितं तद् वेदान्तिनां पक्षे न घटते। किन्तु असंसर्गाग्रहः सर्वत्र भवति इति खलु। असंसर्गाग्रहः सर्वत्र अस्ति, लोकेऽपि तथैव प्रवर्तते। संसर्गग्रहेण लोके न प्रवर्तते, असंसर्ग आग्रहमात्रेण प्रवृत्तिर्भवति। कारणकूटमपि गुरुभूतं नास्ति, लघुभूतं कारणकूटम्। अन्यथा संसर्गग्रहः ग्रहार्थं प्रतीक्षा कर्तव्या स्यात्। संसर्गग्रहः कारणमिति मास्तु, संसर्गग्रहः नियतः इति वक्तव्यं खलु। असंसर्गाग्रहो नियतः इति वक्तव्यं, नियतः इति वक्तव्यं। यत्र संसर्गग्रहोऽस्ति तत्रापि असंसर्गाग्रहः अस्ति खलु, सर्वत्र कारणं। प्राभाकरोऽपि इत्थमेव वदति, धर्मभेदेऽपि असंसर्गग्रहो न जायते सर्वत्र इति। सत्यं, तथैव। यदि अनुमितिर्जायते तर्हि तत् कल्पितम्। नीलमुत्पलम् इति ज्ञानात्, नीलमुत्पलम् इति ज्ञानादेव नीलोत्पलवान् हृदः इति ज्ञानं। धर्मविशेषः अपेक्षितः कार्यकारणभावे, धर्मविशेषः नियतः कृतः। यत्र इदानीं नीलो घटः इति ज्ञानं पूर्वमस्ति, तत्र घटस्य उत्पलस्य च संसर्ग इदानीं विशिष्टवैशिष्ट्यावगाहि परामर्शः नावश्यकः इति कारणेन परामर्शः आवश्यकः इति स्वीक्रियते चेदपि परामर्शे यः व्यक्तिविशेषः विषयः स एव पूर्वतन प्रत्यक्षात्मकव्याप्तिज्ञानेपि विषयः। पर्वतीयधूमः, वह्निव्याप्यः अयं धूमः। अयं धूमः इत्युक्ते किं? पर्वतीयधूमः एव खलु। एवं तत्र भ्रमात्मकं ज्ञानं भवति। तदेव। परन्तु पश्चात् यदि मम भ्रमात्मकज्ञानेन इयम् अनुमितिः उत्पन्ना, सिद्ध्या सह चरितार्थः वह्नि यदि लभ्यते तस्य, तर्हि पूर्वं ज्ञानं भ्रमात्मकं वा भ्रमात्मकं वा इति सः न दुःखितो भवेत्। तथा नास्ति। इदानीं गत्वा न प्रत्यक्षीकृतवान् वह्निम्, अनुमितिस्तु जाता। अस्याम् अवस्थायां यदि एवं विविच्य मम भ्रमात्मकव्याप्तिज्ञानेन अथवा भ्रमात्मकपरामर्शज्ञानेन एतादृशवह्निज्ञानं जातम् इति मध्ये, नाम वह्निः प्राप्तेः पूर्वं, प्रवृत्त्या वह्निः प्राप्तेः पूर्वं परामर्शोत्तरं वा अनुमित्युत्तरम् एवं ज्ञानं जायते, तर्हि अनुमितौ तस्य अप्रामाण्यसंशयः भविष्यति। अप्रामाण्यसंशयो न भवति, सः वह्नि गत्वा वह्निः प्राप्तौ वार्यते न, तादृशसंशय एव न अनुभविकः। संशयः भवेत् इति निर्बन्धः नास्ति। तदभ्यन्तरे पर्वतो वह्निवान् स्वतो गृह्यते खलु प्रमातुं, कः क्लेशः अस्ति? स्वतः प्रमातुं गृह्यते। अहं कस्यां दशायां वदामि? अनुमितो सम्पन्नायां व्याप्तिज्ञानस्य भ्रमत्वनिश्चये। पश्यन्तु कथं भ्रमत्वं निश्चेतुं शक्यते तेन? भवद्भिः यथा उपपादितं तावद् विवेचनं क्रियते चेत् अवश्यं भ्रमत्वं निश्चयेत्। तावद् विवेचनं शास्त्रकाराः कुर्वन्ति, लोके जनः न करोति खलु। लोके सः जनः पर्वतो वह्निवान् इति ज्ञानं सम्पद्य सः प्रवर्तते, तस्य भ्रमात्मकं ज्ञानं पूर्वं जातं वा न वा इति तस्य विषये एव नास्ति। तर्हि लौकिकः अपि न संशयते, शास्त्रज्ञास्तु संशयरते इति भविष्यति। शास्त्रज्ञाः न संशयरते, शास्त्रज्ञाः प्रक्रियां निर्वहन्ति। न प्रक्रियानिर्वहः न जायते। इदानीं शास्त्रज्ञानां तु संशयः भविष्यति। शास्त्रज्ञानं संशयो न भवति, शास्त्रे निर्णयो भविष्यति। शास्त्रज्ञानं विचारे क्रियमाणे निर्णयो भविष्यति। विचारे क्रियमाणे व्याप्तिज्ञानस्य भ्रमात्मकत्वम् आगतम्। भ्रमात्मकव्याप्तिज्ञानेन मम अनुमितिः जाता इति कः दोषः? कः दोषः इति तदैव वदन् अस्मि। कोऽपि दोषः नास्ति।
अनुमितिः न जायते इति न वदामि, अनुमितिर्न जायते इति दोषापादनं न क्रियते, अनुमितिः जायते इति भवद्भिः उपपादितं। सरि तदग्रे व्याप्तिज्ञानं मम भ्रमात्मकमासीत् इति यदि सः परामर्शति, परामर्शो न व्याप्तिज्ञानमेव भ्रमात्मकं, परामर्शोऽपि भ्रमात्मकः भविष्यत्येव, उभयं भ्रमात्मकमस्ति। तदानीं मम अनुमितिः या जाता, महानसीय धूमे गृहीतस्य व्याप्तिज्ञानस्य द्वयमपि भ्रमात्मकं, द्वयमपि व्याप्तिरपि अग्रहः खलु जातः, व्याप्तिज्ञानमपि भ्रमात्मकं। इदानीं व्याप्तिस्तु तत्र गृहीता खलु महानसीवह्नौ, तादृशव्याप्तिमान् अयं धूमः इति गृह्यते। अतः अस्मिन्स्तु धूमे व्याप्तिग्रहणं न जातम्, अतः तद्गतव्याप्तिमान् अयं धूमः इति ज्ञानं तु भ्रमात्मकं भवति। अनुमित्युत्तरं परीक्षमाणस्य तदानीं भ्रमात्मकव्याप्तिज्ञानेन मम अनुमितिर्जाता इति यदि सः निश्चिनोति चेत् किं निश्चिनोति चेत् मम जाता अनुमितिः प्रमा न वा इति संशयः तस्य भवितुमर्हति। भवतु, सः संशयः तेन प्रकारान्तरं निवर्तनीयः। न भवतु इति न भवति, लोके न भवति इति तु अनुभवसिद्धः। तथा न मम तु भवत्येव इति भवद्भिः उच्यते चेत् तत् अङ्गीकर्तुं शक्यते वा? यस्य संशयः अस्माभिः नियन्तुं न शक्यते, इदं नियन्तुं न शक्यते। क्वचित् भवति, क्वचित् न भवति। यदि भवति तर्हि प्रकारान्तरेण वार्यतां, यदि न भवति तर्हि अग्रे प्रवर्तिताम् इत्येव। कथं नियन्तुं शक्यते? इदानीं सर्वेषु अपि ज्ञानेषु अविश्वासः एव प्राप्यते भवतः। न किञ्चित् ज्ञान मम तु एवमेव भवति इति शाब्दबोधे कदाचित् वक्तुं शक्येत। एतादृशसंसर्गेण एतद्विशिष्टस्य एतस्य ज्ञानस्य ज्ञानम् एतस्य विशेष्यस्य ज्ञानं भवति इति तस्य संस्कारानुसारेण, शास्त्रसंस्कारानुसारेण शाब्दबोधे भवति। परन्तु अनुमित्युत्तरं मम वह्निज्ञानं प्रमाण वा, मम मदीया अनुमितिः प्रमाण वा इति संशयः भवति इति तु प्रमात्वं गृह्णात्येव। अनन्तरं यदि बाधकप्रत्ययः यदि जायते, कारणदोषज्ञानेनापि संशयः भवति, अप्रामाण्यसंशयः भवति। कारणदोषज्ञानं तदर्थं कारणदोषे भ्रमत्वं निश्चेतव्यं तेन। तदर्थं प्रकारान्तरेण कारणदोषज्ञानं कारणीभूत व्याप्तिज्ञाने भ्रमत्व निर्णयार्थं कोऽपि दोषो वा बाधकज्ञानं वा तेन अन्वेष्टव्यं। तद् भवद्भिः उपपादितं। बाधकज्ञानम् उपलभ्यते। पश्यन्तु आचार्य, अनुमित्यर्थं यः प्रवर्तते तस्य बाधकज्ञानं न उदीयमानं पश्यामः इति वयम्। अहं लौकिकस्य एतादृशसंशयं न आपादयामि, शास्त्रज्ञस्यैव अयं संशयः भविष्यति। शास्त्रज्ञोपि लोकव्यवहारे सः न शास्त्रज्ञः, लोकव्यवहारे सः असंसर्गाग्रहेण प्रवर्तते। यद् ज्ञानं जातं तन् निवारयितुं न शक्यते। शास्त्रेण यद् ज्ञानं जातं भ्रमात्मकव्याप्तिज्ञानेन अनुमितिर्जायते इति शास्त्रेण भवद्भिः साधितं चेत् इतः परं शास्त्रज्ञस्य सः संशयः भविष्यति। अस्तु, संशयः भवति चेत् सः प्रकारान्तरेण निवर्तनीयः। प्रकारान्तरेण संशयः एव न जायते, भविष्यति इति आपादनमिदं। संशयः एव न जायते। तर्हि सामान्यलक्षणा प्रत्यासत्तिः स्वीकर्तव्या एतदर्थं संशयवारणार्थमिति। न सामान्यलक्षण स्वतः प्रामाण्यं गृह्यते, अनुमितौ स्वतः प्रामाण्यं गृह्यते। किन्तु यदि इदानीं स्वतः प्रामाण्यग्रहणमपि किं रूपम् इति विषये विचाराः वर्तन्ते। यथा तत्र प्रकाशिकादौ अनूदितमस्ति तथा स्वतः प्रामाण्यग्रहः न भवति इति मया चिन्त्यते। तथा तु मीमांसकग्रन्थेषु निरूपणं नास्ति। तद्वति तत्प्रकारकत्वं गृह्यते ज्ञाने इति यदनूदितं मीमांसकमतं, तथा तु मीमांसकग्रन्थेषु नास्ति। तद्वति तत्प्रकारकत्वं न गृह्यते ज्ञानेन। प्रामाण्यस्वरूपमेव अन्य वस्तुतः प्रामाण्यस्वरूपमेव अन्यादृशमस्ति। अर्थतथात्वम् इदमेव प्रामाण्यम् इति। अस्तु, एतावता सामान्यलक्षणा प्रत्यासत्तिः स्वीकर्तव्या इत्येव मया स्थापनीयमस्ति। तदेव स्थाप्यते। यदि किञ्चित् वाक् स्खलिता अस्ति तर्हि क्षन्तव्यमिति। अनेन कार्यक्रमेण केचन नूतनाः ग्रन्थाः अस्माभिः अवलोकिताः। तदर्थं सर्वेषामपि कृते धन्यवादान् व्याहृत्य वाचमुपसम्। एतावत्पर्यन्तं सामान्यलक्षणाप्रत्यास्ति विषयमुपस्थापितवद्भ्यः डाक्टर् वासुदेवन् महोदयेभ्यः धन्यवादान् समर्पयामि। इदानीं डाक्टर् हरिहरन् महोदयान् प्रार्थये स्वविषयम् उपस्थापयन्तु। श्रीगुरुभ्यो नमः। उपस्थितान् सर्वान् विदुषः अभिवन्द्य सभाध्यक्षान् प्रणम्य अनेकशास्त्रेषु कृतभूरिपरिश्रमान् विदुषः च प्रणम्य मह्यं प्रदत्तः विषयः अस्ति अभावस्य प्रत्यक्षागम्यत्वविचारः इति मीमांसाशास्त्रदृष्ट्या वक्तव्यमिति। तद्विषये यथामति यद्यपि लघुः एव अंशः शास्त्रदीपिकादौ ग्रन्थे प्रतिपादितः,
तथापि एतदर्थं कांश्चन अन्यान् ग्रन्थान् शास्त्रदीपिकायाः व्याख्यानभूतः यः ग्रन्थः युक्तिस्नेहप्रपूरिणी ग्रन्थः अथ च मानमेयोदयग्रन्थः मानमेयोदयस्य मूलभूतः नीतितत्त्वाविर्भावः इति ग्रन्थः इति एतान् ग्रन्थान् आश्रित्य किञ्चिदिव सज्जीकृत्य आगतवान् अस्मि तदेव अहम् इदानीं भवतां पुरतः उपस्थापयितुम् इच्छामि तत्र शास्त्रदीपिकास्थाः काश्चन पङ्क्तीः इदानीम् अनुसन्धातुम् इच्छामि तत्र अवगमसौकर्यार्थम् आदौ अभावविषये किञ्चित् विचार्य अनन्तरम् अभावस्य प्रत्यक्षागम्यत्वम् इति विषये प्रवेष्टुम् इच्छामि तत्र शास्त्रदीपिकायाम् एवं निरूपणं प्रदत्तं वर्तते अभावोऽपि प्रमाणाभावः नास्तीत्यस्यार्थस्य असन्निकृष्टस्य इति कथं पुनः प्रमाणाभावः प्रमाणलक्षणं विपरीतत्वात् पूर्वोक्त सदुपलम्भक प्रत्यक्षादिप्रमाणपञ्चकाभिप्रायोऽयं प्रमाणशब्दः तदभावश्च षष्ठस्य लक्षणम् इति न अनुपपत्तिः किमस्य प्रमेयम् उक्तं नास्तीत्यस्य अर्थस्य इति सर्वं हि वस्तु सदसदात्मना द्विविधं तद्यदा यत्र सद्रूपेण वर्तते घटादि तत्तदा तत्र प्रत्यक्षादिभिः अस्ति इति प्रतीयते यत्र तु असद्रूपेण वर्तते तत्र सद्रूपेण बोधकानां प्रत्यक्षादीनां सद्रूपबोधनाय उत्पत्तुं योग्यत्वे सत्यपि यः अनुत्पादः दृश्यादर्शन योग्यानुपलम्भादि पर्यायः भाष्ये प्रमाणाभावशब्देन उक्तः तेनैव इन्द्रिय शब्दादिस्थानीयेन नास्ति इति प्रतीयते भूतले अत्र घटो नास्ति इति शास्त्रदीपिका पंक्तिः एतदनु शास्त्रदीपिकायामेव अभाव अनङ्गीकर्तृमतं प्रभाकरमतमानीय महता प्रपञ्चेन तस्य खण्डनं च कृत्वा तदनन्तरं तस्य ऐन्द्रियकत्ववारणं कर्तुम् आरब्धम् तदानीं तच्च न ऐन्द्रियकम् इति अत्र किञ्चित् विवेकः अस्ति नाम शास्त्रदीपिकाकारैस्तावत् प्रत्यक्षगम्यत्वयोग्यता एव यत्र नास्ति अभावज्ञाने तादृशमेव उदाहरणं साक्षात् स्वीकृतं किन्तु शास्त्रदीपिका व्याख्यातारः युक्तिस्नेहप्रपूरिणी कर्तारः श्रीरामचन्द्र आचार्याः रामकृष्णाचार्याः तैः तावत् किञ्चित् शिष्यबुद्धिवैशद्यार्थमिव क्रमेण अभावस्य प्रत्यक्षयोग्यत्वं यत्र सम्भाव्यते तादृशानि स्थलानि आनीय एवं क्रमेण तस्य खण्डनं कृत्वा तदनन्तरं प्रत्यक्षगम्यत्वयोग्यता नास्ति तादृशं स्थलं प्रति गतमस्ति तत्र किञ्चित् वक्तुमिच्छामि तत्र एवं शङ्कापूर्वकम् आरभते निमीलिताक्षस्य पुरुषस्य अभावज्ञानं न जायते उन्मील्य पश्यतस्तु तज्जायते अभावज्ञानम् इत्यतः इन्द्रियजन्यत्वमेव खलु अभावस्य वक्तव्यम् इति तदानीं सन्निकर्षः नास्ति किल इति शङ्कितुं शक्यते सन्निकर्षः अस्ति संयुक्तविशेषणता सन्निकर्षः इत्यादि संयुक्तविशेषणता सन्निकर्षेण तथा च विशेषणता सन्निकर्षेण अभावं ज्ञातुं शक्यते इति उत्तरं दातुं शक्यते तथा च अभावस्य तदानीं मीमांसकैः उच्यते अभावस्य अद्रव्यात्मकत्वात् संयोगः सन्निकर्षः भवितुं नार्हति अभावेन द्रव्ययोरेव संयोगः इति कृत्वा सन्निकर्षः सः वक्तुं न शक्यते संयुक्तविशेषणता सन्निकर्षः वर्तते किल इत्युक्तौ संयुक्तविशेषणता सन्निकर्षः वक्तुमेव न शक्यते तथा हि विशेषणविशेष्यभावनियामकतया सम्बन्धस्य कस्यचित् अनुक्तौ विशेषणविशेष्यभावः सन्निकर्षः न भवति इत्यतः सम्बन्धान्तरमूलक एव सर्वत्र विशेषणविशेषभावसन्निकर्षः भवति तर्हि भावात्मकस्य भूतलस्य घटाभावस्य च स्वरूपसम्बन्धः अस्तु इत्यपि न वक्तुं शक्यते कुतः स्वरूपसम्बन्धस्य सम्बन्धत्वमेव नास्ति स्वरूपसम्बन्धः प्रत्यक्षता नियामकसम्बन्धो नास्ति खलु तदेव नास्ति स्वरूपसम्बन्धः प्रत्यक्षता नियामकसम्बन्धः इति नास्ति वक्तुं शक्यते सः आधाराधेयभावनियामकसम्बन्धः सत्यं भवतु इति आपाद्यते वा प्रत्यक्षता नियामकोऽपि सः अस्तु इति आपाद्यते न कर्तुं शक्यते इत्येव कुतः तादृशसम्बन्धः नास्ति सम्बन्धः नास्ति स्वरूपसम्बन्धः नैव स्वीक्रियते कस्य केन सह भूतलस्य घटाभावेन सह भूतलस्य घटाभावेन सह सम्बन्धः मास्तु इत्येव न मीमांसकमते वदामि न अस्य प्रमाणस्य विचारः विशेषतासन्निकर्षं वदतः खलु स्वरूपसम्बन्धः अपेक्षितः तदानीं तु अभावः अतिरिक्तः स्वीकृतः
स्वीकृत्य विचारः इदानीं का स्थितिरस्ति? अधिकरणात् तदानीं तु अभावस्य वस्तुत्वमेव नास्ति तदानीं प्रमेयत्वं तदर्थं किं प्रमाणम् इत्यादि विचारः न भवति तत्र अधिकरणात्मकत्वम् इत्युक्ते अग्रे गत्वा तत् ज्ञानपर्यन्तम् आनीतं तैः प्राभाग्रेणापि प्रकरणपञ्चिकादिग्रन्थेषु ज्ञानपर्यन्तं ज्ञानमेव अभावस्वरूपम् इति पर्यन्तम् आनीतं कयाचित् युक्त्या इदानीं स्वरूपसम्बन्धः सम्बन्धे भावान्तरम् अभावः इत्यपि पक्षः अस्ति इदानीम् अत्र पश्यामः स्वरूपसम्बन्धः सम्बन्धेव नास्ति इत्यत्र किञ्चित् उच्यते सम्बन्धः नाम किं सम्बन्धः नाम कः नास्ति इति वदतः अभिप्रायः कः स्यात् आधाराधेभावनियामकः अन्यः सम्बन्धः कोऽपि सम्पादने खलु तेनापि कुत्र घटाभावस्य भूतलेन सह इदानीं सः स्वरूपसम्बन्धः प्रत्यक्षता नियामको न स्यात् इत्युक्तं यदा तादृशसम्बन्धस्य एव अभावात् इत्युक्तं एवं तादृशसम्बन्धः एव नास्ति इति वदतः पक्षे घटाभावस्य भूतलेन सह आधाराधेभावनियामकसम्बन्धः कः स्यात् अन्यः भूतले घटाभावस्य आधाराधेभावः अपेक्षितो वा भूतले घटो नास्ति इति प्रत्ययः यथा रूपवान् घटः इति प्रतीतिः भवति तद्वत् घटाभाववत् भूतलम् इति प्रतीतिः जायते प्रतीतिः जायते आधाराधेयभावः केन सम्बन्धेन प्रतीयते इति किञ्चित् वक्तव्यं भवति अस्तु तद्विषये चिन्तयामः व्यञ्जकतालक्षणसम्बन्धः अन्यः व्यञ्जकतालक्षणसम्बन्धः अन्यः अस्तु इदम् तद्विषये चिन्तयामः वस्तुतन्त्रम् अन्यत् वैशिष्ट्यम् इति नाम सम्बन्धः कश्चन सम्बन्धः अङ्गीक्रियते सः सन्निकर्षत्वेन तर्हि तत्र एवमुच्यते सम्बन्धद्वयनिष्ठत्वे सति संसर्गव्यवहारहेतुत्वं सम्बन्धिभिन्नत्वे सति सम्बन्धिद्वयनिष्ठत्वे सति संसर्गव्यवहारहेतुत्वं संसर्गव्यवहारहेतुत्वं एवं सम्बन्धिभिन्नत्वे सति सम्बन्ध्याश्रितत्वम् इत्येव सम्बन्धलक्षणं स्वीक्रियते स्वरूपसम्बन्धे इदं न सम्भवति इति कृत्वा स्वरूपसम्बन्धः सम्बन्धे एव नास्ति इति उक्तं तच्च भावाभावयोः न भवितुमर्हति तद्विशेषणत्वम् अतः नाङ्गीक्रियते अपि च संयुक्तविशेषणता सन्निकर्षः इति सन्निकर्षस्वीकारे रूपादौ अपि तेनैव ज्ञानोत्पत्तेः संयुक्तसमवायादिस्वीकारः अयुक्तः स्यात् कुतः संयुक्तविशेषणता रूपे वर्तते घटेन इन्द्रियसंयोगः वर्तते संयुक्तविशेषणता एव तत्रापि सन्निकर्षः भवतु इति आपादनं क्रियते तत्र आधारतानियामकः अन्यः सम्बन्धः अस्ति अतः एवम् आपादयितुं कुत्र अस्ति रूपादिस्तरे कः अस्ति न इयमेका एव अस्ति तस्यैव सन्निकर्षत्वं स्वीकृतं तथा वा शरि इदानीं समवायः अविद्यमानं किञ्चित् नोच्यते नूतनं न कल्प्यते विद्यते समवायस्तु अस्ति तस्य सन्निकर्षत्वं स्वीक्रियते चक्षुसंयुक्तविशेषणत्वमपि अस्ति तस्य वा स्वीक्रियताम् अस्य वा स्वीक्रियताम् कोऽपि विशेषः नास्ति इदं कुतः न स्वीकृतम् इति अयं महान् प्रश्नः न भवति किन्तु सन्निकर्षसङ्ख्यायां न्यूनता सन्निकर्षः सः अपि सन्निकर्षः अस्ति किल इति आधिक्यं भवति अपि च अन्य आपत्तिः उच्यते तत्र रसस्यापि संयुक्तविशेषणता सन्निकर्षेण चाक्षुषत्वप्रतीतिः स्यात् इति आपादनं तदानीम् उच्यते योग्यत्वं नास्ति किल इति तर्हि योग्यत्वमेव एकं भवता आनीतं तर्हि भवतः अपि गौरवं मास्तु षड्विधसन्निकर्षाः मा सन्तु इदानीं संयुक्तविशेषणत्वं योग्यत्वमपि योजितं किल तर्हि रसस्य योग्यत्वं नास्ति इति कृत्वा सन्निकर्षो न जायते संयुक्तविशेषणता सन्निकर्षेण चाक्षुषत्वं न जायते तर्हि संयोगः संयुक्तविशेषणता संयुक्तविशेषणविशेषणता इत्येव सन्निकर्षं व्यवस्थापयन्तु षड्विधसन्निकर्षादिकं श्रमेण मा आनयन्तु इति एकम् आपादनं कृतं तथा च किं वर्तते अभावभूतलयोः अभेदः भवतु वा इति प्रश्नः क्रियते चेत् तथा न भेदेनैव ज्ञायते इह भूतले घटो नास्ति इत्येव खलु ज्ञायते अतः तदपि वक्तुं न शक्यते इति तैः इन्द्रियगम्यत्वम् अभावस्य इन्द्रियजन्यज्ञानविषयत्वं नाङ्गीकृतम् इति युक्तिस्नेहप्रपूर्णिकारैः समाहितं तदनन्तरं एतेपि शास्त्रदीपिकापङ्क्तिं प्रति व्याख्यातुं शास्त्रदीपिकापङ्क्तीनां व्याख्यानम् आरभन्ते शास्त्रदीपिकाकारैस्तावत् साक्षात् इन्द्रिययोग्यत्वं नास्ति तादृश अभावे स्वीकृतः यथा माध्याह्निककाले कस्यचित् निकटे इह प्रातःकाले कश्चन माथुरः दीर्घतमः लोहिताक्षः दृष्टो वा इति पृष्टे सति सः उत्तरं ददाति मया न दृष्टः इति प्रातःकालीन अभावम् इदानीं सः जानाति
तदानीम् इन्द्रियसन्निकर्षादि अवकाशः एव नास्ति तथा च इन्द्रियगम्यत्वम् अभावस्य नास्ति एव इति यः तत् भावस्य प्रत्यक्षं भवति इति कथयताम् अभावविषयकं ज्ञानं सर्वं प्रत्यक्षमिति नाशयः सत्यं यदि सः आशयः स्यात् तर्हि इयम् आपत्तिः युज्येत तर्हि किं वक्तव्यम् अस्य अभावस्य प्रातःकालीनः यः अभावः सः अनुमित्यात्मकः इति इति वक्तव्यम् वा स्मरणात्मकः इति वा वक्तुं शक्येत इदानीं यः प्रातःकालीन अभावस्य इदानीं यत् ज्ञानं कालेव अभावः अस्ति इदानीं यत् ज्ञानं तत् अनुमित्यात्मकमिति वा स्मरणात्मकमिति वा वक्तुं शक्येत तद् वक्तुं न शक्यते स्मरणस्य उपादनीयम् इति उपपाद्यते प्रातःकालीन अभावः स्मर्तुं न शक्यते कुतः प्रातःकाले अभावः न अनुभूतः सः इदानीमेव अनुभूयते तर्हि कथं कथयेत् कुतः प्रतियोगि ज्ञानं नास्ति तदेव न एवमस्ति प्रातः वनं गतः वने सिंहो नास्ति इति तस्य ज्ञानं न जातं तस्य प्रतियोगिस्मरणं नास्ति सिंहम् अन्वेष्टुं न गतवान् खलु सिंहो नास्ति इति ज्ञानं तस्य न जातम् इदानीं मध्याह्ने सिंहमपि न दृष्टवान् न दृष्टवान् परन्तु सिंहो नास्ति इति ज्ञानमपि न जातम् इदानीं मध्याह्ने तम् अन्यः पृच्छति प्रातः वने सिंहः आसीत् वा इति पृच्छति सः वदति प्रातः सिंहः वने नासीत् इति यदि तर्हि प्रातः यदि सिंहः तत्र स्यात् तर्हि अवश्यं मम चक्षुर्गोचरः स्यात् इति स्मर्येत खलु इति खलु तदेव आचार्य तत्र एवमुच्यते इदानीमेव तस्य अभावज्ञानं जायते प्रातःकालिकाभावस्य इदानीं ज्ञानं जायते इदानीं जायमानं ज्ञानं प्रत्यक्षम् इति तु वक्तुं न शक्यते स्मरणम् इत्यपि वक्तुं न शक्यते पूर्वम् अनुभूतत्वाभावात् विषयस्य अतः अनुपलब्धिगम्यत्वम् इति वक्तव्यम् तत्र एवमस्ति योग्यत्वम् इदानीम् अनुमितिः भवितुम् अर्हति वा इति चिन्तनीयम् परोक्षा भवति अनुमितिः नैयायिकानां मते भवति कथं प्रत्यक्षम् इति तु नैयायिकोऽपि वक्तुं न शक्नोति परन्तु अनुमितिः इति वक्तुं प्रयतेत नैयायिकः प्रयतेत अस्माकम् अनुमितिर्न जायते इति मीमांसकानां प्रातःकालीन अभावविषये तदेव नैयायिक अस्माकम् अनुमितिर्न जायते इति ज्ञानं तु सर्वेषां जायते ज्ञानं किम् अनुमित्यात्मकं वा अथवा इदम् अनुपलब्ध्या ज्ञायते इत्येव अनुपलब्ध्या गम्यते इत्येव तस्य अनुमित्यात्मकत्वं मास्तु इति एतैः वार्यते एवमस्ति तत्र अत एव प्रमाणाभावः इत्यस्य द्वेधा अर्थः स्वीकर्तव्यः दृश्यादर्शनं स्मर्तव्यास्मरणम् एतदपि ज्ञानं गमयति नाम अभावज्ञानम् उत्पादयति इति प्रतियोग्यनुपलब्ध्या तद्देशस्य तदभाववत्वम् अनुमातुं शक्यते प्रतियोग्यनुपलब्ध्या तद्देशे तदभावः अनुमातुं शक्यते प्रतियोग्यानुपलब्धिः हेतु इति एवम् अयं देशः एतादृश अभावः आसीत् तत्र किमस्ति प्रतियोग्यनुपलब्धिज्ञानम् आवश्यकं प्रतियोग्यनुपलब्धिरपि अभावात्मिका अस्ति प्रतियोग्यनुपलब्धिरेव उपलब्धि अभावः स्वरूपतः कारणं स्वरूपतः न अनुमितौ तु हेतुः ज्ञातः एव कारणं भवति अनुमितौ उपलब्ध्यभावः ज्ञातव्यः क्लेशः अस्ति कथम् उपपादनीयमिति नैयायिकैरपि उपलब्ध्यभावः खलु प्रतियोग्युपलब्ध्यभावः तदपि वक्तुं शक्यते अन्यानुमितिः सत्यं तदेव दीर्घं गन्तुं चिन्तनीयं तर्हि स्मरणं स्यात् यदि उपलभ्येत तर्हि स्मरणं स्यात् यदि उपलभ्येत तर्हि स्मरणं अनुमानं किं तेन तर्केण अनुमातुं शक्यते इति उपलब्ध्यभावः भावात्मकः कश्चित् हेतुः प्रयुज्यताम् इति तेषां अवगतम् एषः तर्कः अस्ति तन्मूलकं किञ्चित् अनुमानं भवितुम् अर्हति इति साधयितुं शक्यते तत्र एवमस्ति स्मरणेन शक्यते क्लेशेन प्रथमतः कः हेतुः भवति प्रत्यक्ष अभावः एव हेतुः भवति परन्तु सः अभावः प्रत्यक्षः भवति कः अभावः इदानीं स्मृत्यभावः इदानीं भावः प्रत्यक्षो नास्ति मीमांसकानां नास्ति तेषां दृष्ट्या तैः अनुमातुं शक्यते अस्मिन् स्थले ते किं वदेयुः अनुमितिमेव वक्तुं शक्नुवन्ति ते प्रत्यक्षं वक्तुं न शक्नुवन्ति षष्ठप्रमाणं नाङ्गीकुर्वन्ति तर्हि ते किं वदेयुः स्मृत्यभावेन अनुभवाभावेन वस्तुनः अभावं ते कथञ्चित् साधयितुं शक्नुवन्ति तथा तैः वक्तव्यं भवति
एवं रीत्या कालान्तरीय अभावज्ञानस्य अनुपलब्धिगम्यत्वे अवश्यम् अङ्गीकार्ये अनुपरत इन्द्रियव्यापारस्य इदानीं यदभावज्ञानं जायते भूतले घटो नास्ति इत्याद्याकारकं तदपि क्लुप्तस्य तस्यैव अनुपलब्धेः प्रमाण तत्रापि अनुपलब्धेः एव प्रमाणत्वं स्वीकुर्वन्ति इति उक्तम्। इदानीं मानमेयोदय रीत्या किञ्चिदिव वक्तुमिच्छामि। तत्र कानिचन पद्यानि उच्यन्ते। अनुपलब्धिप्रमाणं एतैः उच्यते अथोपलम्भयोग्यत्वे सत्यप्यनुपलम्भनम् अभावाख्यं प्रमाणं स्याद् अभावस्य अवबोधकम् इति। इदं श्लोकार्थस्तु स्पष्टः। अथ किम् उपलम्भयोग्यत्वे सत्यपि अनुपलम्भनम् अभावाख्यं प्रमाणम् इति। योग्यत्वं नाम किम् इति तावत् किञ्चित् मानमेयोदयकारैः विशदीकृतम्। विषयं तदधीनांश्च सन्निकर्षादिकान् विना उपलम्भस्य सामग्रीसम्पत्तिः खलु योग्यता इति। विषयः न ज्ञातव्यः इत्युक्तौ प्रतियोगिनः इदानीं ज्ञानं न भवेत्। एवं विषयोपलम्भकसामग्री इन्द्रियसन्निकर्ष तत्तु ज्ञानस्य कारणं नास्ति एव, सामग्रीज्ञानं कारणं नास्ति एव। एतदतिरिच्य विषयस्य उपलम्भार्थं नाम यद्यत् सामग्रीकोटौ प्रविष्टं तत्सर्वम् अस्ति, विषयस्तु नोपलभ्यते इति दशायाम् अभावज्ञानं जायते। तथा च किम् एतैः आनीतम् इत्युक्तौ अनुपलब्धिः स्वरूपसत्या कारणं, योग्यता तु ज्ञाता सती कारणं। तथा च योग्यताज्ञानसहकृत अर्थ अनुपलब्धिः अभावं प्रमापयति इति एतैः आनीतम्। तेन च इति एवं वदता ग्रन्थकारेण किं सूचितम् इत्युक्तौ इन्द्रियस्य सामग्री योग्यताज्ञानं प्रति चारितार्थ्यम् उक्त्वा अन्यथा सिद्धत्वमेव अभावं प्रति आनीयते इति एवमस्ति। तत्र किञ्चित् पङ्क्तिनेव पठित्वा वदामि। उपलम्भस्य सामग्री सम्पत्तिः खलु योग्यता सा च ज्ञाततया भावज्ञानस्य सहकारिणी अज्ञातोऽनुपलम्भस्तु सत्तामात्रेण बोधकः इति। अस्य अर्थः एव इदानीम् उक्तः। तथा च घटादिविषयकः उपलब्ध्यभावः घटज्ञानग्राहकयोग्यसामग्रीज्ञानसहकृतः सन् घटाद्यभावज्ञानं जनयति इति अर्थः फलति। तथा च अत्र एवमस्ति योग्यत्वावगमार्थं हि सूक्ष्मार्थाभाववेदने। इन्द्रियस्य कुत्र उपयोगः इति एतैः वक्तुमारभ्यते। योग्यत्वावगमार्थं हि सूक्ष्मार्थ अभाववेदने सूक्ष्मबोधकनेत्रांशु सम्पातार्थं प्रयत्यते। योग्यत्वस्य च सन्देहे विपर्यासेऽथवा सति अभावेऽपि हि सन्देहः भ्रमो वा अस्त्येव तद्यथा। योग्यत्वज्ञानार्थम् इन्द्रियव्यापारः क्रियते। योग्यत्वभ्रमः अस्ति चेत् अभावेऽपि भ्रमो जायते। तद् अत्र अग्रिमश्लोकेन विशदीक्रियते। तमसि भ्रष्टम् अन्विष्यन् कराभ्याम् अङ्गुलीयकं सर्वोर्वीस्पर्शसन्देहात् अभावेऽप्येति संशयम्। इदानीं तमसि अङ्गुलीयकं नष्टं, तदानीं सर्वत्र अन्वेषणं करोति, स्पार्शेन्द्रियप्रत्यक्षं भवति वा इत्येतदर्थं प्रयत्नं करोति। सर्वोर्वीस्पर्शसन्देहः भवति चेत् इदानीम् अभावं न ज्ञातुं शक्नोति। अभावेपि सन्दिग्धं ज्ञानमेव प्राप्नोति। मया सर्वत्र स्पर्शः कृतो वा न वा न ज्ञायते, अतः प्रकाशपर्यन्तं प्रतीक्षामहे इति वदति। तथैव यदि सर्वतः अस्पृष्ट्वापि स्पृष्टमिति सः भ्रान्तः, तदानीं भ्रमात्मक अभावज्ञानमपि सम्पादयति। तथा च सर्वोर्वीस्पर्शार्थं प्रयत्नः किमर्थं क्रियते? योग्यत्वावगमार्थं। तथा च योग्यत्वज्ञानसम्पादनार्थम् इन्द्रियस्य व्यापारो भवति। तत्सहकृत अनुपलब्ध्या विषयस्य उपलब्ध्यभावेन अभावः प्रमीयते इति फलितम्। अस्मिन् सन्दर्भे एतद् ग्रन्थस्य मूलभूतनीतितत्त्वाविर्भावग्रन्थानुसारं किञ्चित् वक्तुमिच्छामि। तत्र चिदानन्दपण्डितैः अत्र अभावस्य ऐन्द्रियकत्वं विशङ्क्य वारितम्। तत्र एवं शङ्का, ननु अभावस्य इन्द्रियान्वयव्यतिरेक अनुविधानात् ऐन्द्रियकत्वमेव उच्यताम्। अत्र उच्यते अभावज्ञानौपैकयोग्यताज्ञापकतया इन्द्रियम् अन्यथा सिद्धमिति। अत एव अयं विषयः यद्यपि भट्टतिरिमहोदयैः नानीतः तथापि सूचितः। तत्र एवमस्ति,
ननु अभावज्ञान उपैक योग्यता ज्ञापकतया इन्द्रियम् अन्यथा सिद्धमिति तत्र शङ्का क्रियते रूपज्ञानेपि इन्द्रियस्य अन्यथा सिद्धिः स्यात् नाम रूपज्ञानार्थं यद् अपेक्षितं द्रव्यसंयोगः तेन इन्द्रियम् अन्यथा सिद्धमिति रूपज्ञानेपि अन्यथा सिद्धत्वम् आनेतुं शक्यते किल अभावज्ञाने यथा इति शङ्कायां तत्र उच्यते रूपप्रत्यक्षे नाम चक्षुः इति इन्द्रियं सिद्ध्यदेव रूपप्रत्यक्षकारणतया एव सिद्ध्यति अभावस्थले तथा नास्ति अभावस्थले इन्द्रियं कारणं वा अनुपलब्धिः कारणं वा इत्येव तत्र शङ्कायां भवामः चक्षुरिन्द्रियम् इति एकः पदार्थः सिद्ध्यन्नेव सः रूपज्ञानकारणतया एव सिद्ध्यति अभावज्ञानं प्रति इन्द्रियस्य कारणत्वं वक्तव्यं चेत् अन्योन्यापत्ति अत्र चक्रकम् इति ग्रन्थकारैः उक्तम् अन्योन्याश्रयः अपि वक्तुं शक्यते इति भाति किमित्युक्तौ इन्द्रियम् अभावज्ञानं प्रति कारणम् इति सिद्ध्येदिति चेत् मध्ये योग्यानुपलब्धेः व्यापारत्वं वक्तव्यं योग्यानुपलब्धेः व्यापारत्वं वक्तव्यं चेत् तस्य व्यापारत्वं नाम तज्जन्यत्वे तज्जन्यजनकत्वं किल तदानीं तस्य योग्यानुपलब्धि तदर्थम् इन्द्रियस्य किं कारणत्वं निश्चेतव्यं भविष्यति इन्द्रियस्य कारणत्वं तु इदानीं न निश्चितम् इत्येवं रीत्या श्रमः भवति अतः तत्र अनुपलब्ध्या एव नाम अत्र तावत् इन्द्रियस्य एवं रीत्या मदुक्तरीत्या अन्यथा सिद्धिः एव वक्तुं शक्यते इति तैः नीतितत्त्वाविभावकारैः उक्तं कथं तत्र अन्योन्याश्रयः उपपादितः चक्रकं वा अन्योन्याश्रयो वा इन्द्रियस्य अभावज्ञानं प्रति कारणत्वं वक्तव्यं चेत् अस्य व्यापारः नाम योग्यानुपलब्धेः व्यापारस्थाने आनेतव्यम् अयं व्यापारः इति निश्चेतव्यश्चेत् इन्द्रियस्य कारणत्वं निर्णेतव्यं भविष्यति इत्येवं श्रमः तत्र भवति इन्द्रियत्वम् इन्द्रियस्य कारणत्वम् अस्ति न वा इति इदानीं शङ्कायां भवामः अतः तदपेक्षया योग्यानुपलब्धि ज्ञानार्थमेव इन्द्रियस्य इदं कारणत्वं स्वीकृत्य तेन चारितार्थ्यम् उक्त्वा अत्र अन्यथा सिद्धत्वमेव वदामः इति नीतितत्त्वाविर्भावकारैः आनीतम् इतः परं मानमेयोदयग्रन्थादेव कानिचन अनुमानानि नैयायिकपक्षतः आनीय तेषां वारणं कृतमस्ति तानि क्रमेण पठितुमिच्छामि किञ्चित् शीघ्रं समाप्य तत्र प्रतिपत्तेरपारोक्ष्यात् इन्द्रियस्य अनुपक्षयात् अज्ञातकरणत्वाच्च भावावेशाच्च चेतसः इति पङ्क्तिः यतैः उदयनाचार्याणां पङ्क्तिः स्मर्यते तत्र क्रमेण एतानि अनुमानानि स्वीकृत्य तेषाम् अनुमानानां समाधानं यतैः दीयते तत्र आदौ एकम् अनुमानम् अभावः प्रत्यक्षः अपरोक्षप्रतीतत्वात् घटादिवत् इति तत्र अभावस्य अपरोक्षप्रतीतत्वाभावात् स्वरूपासिद्धः हेतुः इत्युक्तौ भूतलादेः भूतलादेः अपरोक्षप्रतीतत्वादेव अभावस्यापि तत्त्वभ्रमः आयुष्मतामिति उक्तं नाम अभावज्ञानं यत् जातं तद् अपरोक्षम् इति अनुव्यवसायेन इत्युक्तौ किं प्रत्यभिज्ञाबलेन खलु साधयति तथा नास्ति भूतलमेव भवता प्रत्यक्षं जातं तद्वशात् अभावोऽपि प्रत्यक्षः इति भवता अवगतं वस्तुतः अधिकरणस्यैव प्रत्यक्षत्वम् इति एतैः तदनुमानं वार्यते द्वितीयम् अनुमानम् अभावज्ञानं प्रत्यक्षम् अनुपक्षीण इन्द्रियजन्यत्वात् घटज्ञानवत् इति तद्वार्यते अयं हेतुः विशेषासिद्धः इति पूर्वोक्तयोग्यतासिद्धौ तदर्थं पङ्क्तिः उच्यते पूर्वोक्तयोग्यतासिद्धौ उपक्षीणम् इहेन्द्रियं तदस्माभिः इदानीमेव वारितं ग्राह्या च अभावबोधार्थं योग्यता तार्किकैरपि योग्यताज्ञानार्थम् इन्द्रियं भवतामपि अपेक्षितं तार्किकैरपि घटो यदि भवेदत्र तर्हि गृह्येत भूमिवत् इति तर्कात्मना तेऽपि योग्यतामेव गृह्णते अस्ति चेत् उपलभ्येते त्यस्य कोऽर्थो विचार्यताम् घटाद् अन्योत्र सर्वोऽपि ज्ञानहेतुरभूदिति यदि स्याद् उपलभ्येत इत्यस्य कः अर्थः यदि घटः स्याद् उपलभ्येत तर्हि घटः नास्ति घटग्राहिका सामग्री अस्ति इत्येव खलु भवतः अपि अर्थः तथा च तादृश अर्थज्ञानार्थमेव इन्द्रियम् उपक्षीणम् इति विशेषासिद्धिः तत्र अनुमाने उक्तं तृतीयम् अनुमानम् घटः इति विषयमेकं विहाय अन्यत् सर्वं घटग्रहणे कारणमस्ति इति ज्ञातुम् इन्द्रियम् अपेक्षितं तेन उपक्षीणम्
तृतीयम् अनुमानम् अभावज्ञानं प्रत्यक्षम् अज्ञातकरणत्वात् घटादिवत् इति। तत् स्मृतौ अनैकान्तिकं, नाम करणं न ज्ञायते इत्युक्तौ घटप्रत्यक्षे इन्द्रियं न ज्ञायते किन्तु घटः ज्ञायते। अभावप्रत्यक्षेपि केन अभावः गृहीतः इति न ज्ञायते इति तैः उक्तम्, एकम् अनुमानम् उक्तं। तदर्थमुच्यते स्मृतौ व्यभिचारः भवति। स्मृतौ अपि करणं संस्कारः अस्माभिः न ज्ञायते, संस्कारः अज्ञातः सन्नेव स्मृतिं जनयति इति तत्र व्यभिचारः प्रदर्शितः। तद् एवमुच्यते संस्कारो हि स्मृतौ हेतुः स च अज्ञातः अवबोधकः अज्ञातकरणेष्वेवं स्मृतिर्नाध्यक्षतां गता इति। अनन्तरं चतुर्थम् अनुमानमुच्यते अभावज्ञानं भावरूपकरणाविष्टमनोजन्यं ज्ञानत्वात् ज्ञानान्तरवत् इति अनुमानं। तस्य सत्प्रतिपक्षः उच्यते अभावज्ञानम् इन्द्रियेतरकरणकम् अभावज्ञानत्वात् अनुमेयाभावज्ञानवत् इति। नाम यत्र अभावः अनुमेयः भवति तत्र इन्द्रियजन्यत्वमेव नास्ति, भावरूप कारणाविष्टमनोजन्यम् इति एतैः आनीतं तार्किकैः। इत्युक्तौ भावरूपं यत् करणम् इन्द्रियादि तदाविष्टमनोजन्यम् इति तैः अनुमानं कृतं। तस्य सत्प्रतिपक्षः उच्यते अभावज्ञानम् इन्द्रियेतरकरणकम् अभावज्ञानत्वात् अनुमेयाभावज्ञानवत् इति प्रतिपक्षी हेतुः उक्तः। तदनन्तरं पञ्चमम् अनुमानम् अभावज्ञानम् इन्द्रियेतरकरणकम् इन्द्रियदोषेण दूष्यमाणत्वात् यथा चक्षुर्दोषेण दूष्यमाणं रूपज्ञानं चक्षुःकरणकम् इति एकम् अनुमानम् उक्तम्। अयमपि हेतुः असिद्धः इति उच्यते। तत्र इन्द्रियदोषः अयं नास्ति, न खलु इन्द्रियदोषः स्यात् अभावभ्रमकारणं योग्यताभ्रम एव अत्र तत्कारणम् इति ईरितम् इति एतैः तदपि वारितम्। एवं रीत्या इतोपि अनुमानद्वयं वर्तते, उक्त्वा समापयामि वा? अस्तु, एतावता अहं वाचा उपसंहरामि। नमस्कारः। अभावस्य प्रत्यक्ष आगम्यत्व विचारम् उपस्थापितवद्भ्यः डॉक्टर हरिहरन् महोदयेभ्यः धन्यवादाः। इदानीं राघवेन्द्रमहोदयान् सम्प्रार्थये संग्रहेण स्वविषयम् उपस्थापयन्तु। ओं नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। श्रीगुरुभ्यो नमः। अत्र समुपस्थितान् सर्वानपि विदुषः प्रणम्य विवक्षितं विषयं संग्रहेण इव अत्र उपस्थापयितुं प्रयते। ईश्वरः अनुमानप्रमाणेन शब्देन च साध्यते नैयायिकैः इति प्रसिद्धमेव वर्तते। स च ईश्वरः ज्ञान इच्छाकृतिमान् भवति इत्यपि प्रसिद्धमेव अस्ति। तत्र तस्य ईश्वरस्य ज्ञानं कीदृशम् इति कश्चन विचारः करणीयः अस्ति। यद्यपि ईश्वरस्य ज्ञानं कीदृशमिति विषये तथा विचारः प्राचीनग्रन्थेषु वा नोपलभ्यते, नव्यग्रन्थेषु वर्तते, प्राचीनग्रन्थेषु नोपलभ्यते। अतः तत्र कश्चन विचारः प्रसक्तः इति कृत्वा तस्मिन् विषये किञ्चित् विचारयामि। तत्र प्रत्यक्षलक्षणं तावत् तत्रापि ज्ञानविषये एव विचारः इत्यतः तर्हि ज्ञानं कीदृशम् इति चेत् अनुभवः स्मरणमिति द्विविधम् इति प्रसिद्धमेव अस्ति। तत्र च अनुभवः चतुर्विधः इति प्रसिद्धं वर्तते। तत्र च प्रत्यक्षमिति प्रथमः अनुभवः। तच्च प्रत्यक्षं कीदृशम् इत्युक्ते इन्द्रियकरणकं भवति प्रत्यक्षम्। अतः तदनुरोधेनैव तत्र सूत्रकारादिभिः प्रत्यक्षस्य लक्षणम् उक्तं। तत्तु श्रुतमेव अस्ति, इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानम् अव्यपदेश्यम् इत्यादिना। अतः इन्द्रियार्थसन्निकर्षजन्यत्वे सति ज्ञानत्वमिति तस्य लक्षणं वक्तुं शक्यते। किन्तु अस्मिन् विषये तत्र प्रकरणग्रन्थेषु कश्चन विचारः कृतः। इदं लक्षणम् ईश्वरीयज्ञाने अव्याप्तं भवति किल इति। यतः नित्यत्वात् ईश्वरज्ञानस्य इन्द्रियजन्यत्वं नास्ति इति कृत्वा अस्य लक्षणस्य समन्वयो न भवति इति अव्याप्तिरस्त्येव इति इत्युक्त्वा लक्षणान्तरं कृतं। तर्हि सूत्रं यदस्ति लक्षणप्रतिपादकं सूत्रं
सत्यम् इति अग्रे उक्तम् इदं वक्तव्यमस्ति। तर्हि सूत्रकारेण यद् लक्षणं प्रणीतं तदयुक्तं स्यात् इति आक्षिप्य तर्हि इदं जन्यप्रत्यक्षस्यैव लक्षणम् इत्युक्तम्। अनेनैव इदं गम्यते किमित्युक्ते ईश्वरस्य ज्ञानं प्रत्यक्षं नैव भवति इति। प्रत्यक्षं न भवति इत्येव वदामि। प्राचीनानां मते स्थित्वा उच्यते इदानीं प्रत्यक्षं भवति इति स्वीकृत्य ज्ञानाकरणकत्वे सति ज्ञानत्वम् इति लक्षणं प्रणीतं। तद् अन्यया वासनया वदामि। सूत्रं संकोचनीयम् इति। अत्रैव विचारः प्रसक्तः। तर्हि तत्र प्रकरणग्रन्थकारस्यापि अयम् आशयः। कः आशयः इत्युक्ते प्रत्यक्षस्य लक्षणं यत् प्रणीतं सूत्रकारेण यदुपदिष्टमस्ति तत् जन्यप्रत्यक्षस्य इत्युक्तम्। इत्युक्ते कः अभिप्रायः? सूत्रकारेण तु प्रत्यक्षस्यैव लक्षणम् उपदिष्टमस्ति, प्रत्यक्षम् इत्येव उक्तमस्ति। तर्हि कः अभिप्रायो जातः इत्युक्ते प्रत्यक्षं नाम इन्द्रियार्थसन्निकर्षजन्यमेव। किञ्च तत्र प्रत्यक्षत्वप्रयोजकं किम् इति विचार्यमाणे तत्र दार्शनिकेषु विप्रतिपत्तिः वर्तते। प्रत्यक्षत्वप्रयोजकं किम् इत्यस्मिन् विषये तत्र च नैयायिकानां कः अभिप्रायः इति चेत् इन्द्रियार्थसन्निकर्षः एव प्रत्यक्षप्रयोजकत्वेन स्वीक्रियते, न तु अन्यादृशः कश्चन पदार्थः। इत्यतः इन्द्रियार्थसन्निकर्षः एव प्रत्यक्षत्वप्रयोजकत्वेन यदा स्वीक्रियते तदानीं तादृश इन्द्रियार्थसन्निकर्षेण उत्पद्यमानं ज्ञानमेव प्रत्यक्षमिति वक्तव्यं स्यात्। सत्यम्, जन्यत्वम् इति स्वीक्रियते, चिन्ता नास्ति, अन्यथा संसर्गकोटो प्रविशति तावदेव। अतः इदानीम् एतादृशं प्रत्यक्षत्वप्रयोजकं प्रदर्शयता नैयायिकेन किं वक्तव्यम् इति चेत् तर्हि ईश्वरीयज्ञाने एतादृशप्रयोजकस्य अभावात् प्रत्यक्षत्वं कथम् अङ्गीकर्तुं शक्यते? अतः तदपि नैव सम्भवति इति व्यवस्थापनीयं भवति इत्याशयः। तर्हि अस्तु, तर्हि ईश्वरः कथं सिद्ध्यति इति चिन्तयामः। तदानीमपि किञ्चित् स्पष्टतया ज्ञायते। ईश्वरः कथं सिद्ध्यति इति चेत् तत्र क्षित्यङ्कुरादिकं सकर्तृकं कार्यत्वात् घटवतु इत्याद्यनुमानेन साध्यते। आगमः अपि अनन्तरं तत्र प्रमाणं भवति इति नैयायिकानाम् आशयः। तत्र च कर्तृत्वम् ईश्वरस्य अवश्यं स्वीकरणीयम्। कर्तृत्वं च कीदृशम् इति चेत् सोपादानगोचर अपरोक्षज्ञानचिकीर्षा कृतिमत्वरूपम्। तर्हि तादृशं कर्तृत्वम् ईश्वरस्य नोपपद्यते किल इति एतदुपरि आक्षेपः भवेत्। यदि ईश्वरस्य ज्ञानं प्रत्यक्षमिति नोच्यते, अपरोक्षमिति नोच्यते, तर्हि ईश्वरस्य कर्तृत्वं न स्यात् इति एतदुपरि आक्षेपः सम्पादनीयः अस्ति। किन्तु सत्यं सत्यं प्रत्यक्षज्ञानानि बहूनि सन्ति, भवतु। तावता किमुक्तं भवति? जन्यज्ञानेषु अन्यतमं प्रत्यक्षमिति उक्तं भवति किल? तावतापि न प्रत्यक्षं भवति। एवं न, जन्यज्ञानेषु इदानीं जन्यज्ञानेषु इत्युक्तं किल? इदानीं भवद्भिरेव इदम् अङ्गीकृतं भवति। जन्यज्ञानेषु इत्युक्तत्वात् जन्यज्ञानेश्वरज्ञानसाधारण्येन प्रत्यक्षत्वम् इति धर्मः एकश्चेत् प्रयोजकमपि एकं वक्तव्यं भवेत्। तदानीं पुनः जन्यज्ञानेषु तस्य प्रत्यक्षत्वम् अन्यादृशम् इति चेत् इदं प्रत्यक्षत्वं नास्ति, शब्दः एकश्चेदपि अर्थः भिन्नः भविष्यति। नो चेत् प्रयोजकमपि एकं वक्तव्यम् इति स्यात्। अस्तु, इदानीं किं भवति? तर्हि अपरोक्षज्ञानं यदि नास्ति तर्हि ईश्वरस्य कर्तृत्वं न स्यात् इति आक्षेपस्तु सिद्ध्यति, प्राप्नोति। तर्हि तत्र किं वक्तव्यम् इत्युक्ते सोपादानगोचर अपरोक्षज्ञानचिकीर्षा कृतिमत्वम् इति कर्तृत्वं नास्ति, कृत्याश्रयत्वमेव कर्तृत्वं। लाघवात् तत् स्वीक्रियते इति दिनकरीकारोक्तरीत्या इदमेव स्वीकरणीयम्। अतः तत्रापि अपरोक्षत्वादि प्रवेशः नैव अपेक्षते कर्तृत्वशरीरे। अतः अयमपि आक्षेपः नैव सम्भवति इति कृत्वा ईश्वरस्य ज्ञानं प्रत्यक्षरूपमेव इति वक्तुं न शक्यते, किमपि प्रमाणं नास्ति। अस्तु, तर्हि ग्रन्थेषु कुत्रचित् तादृशं वाक्यं वा तादृशं किञ्चित् उपलभ्यते वा इति यदि परिशीलयामः तत्रापि नोपलभ्यते। समानतन्त्रे वैशेषिकदर्शनेपि बुद्धेः यदा निरूपणं कृतं तस्मिन् अवसरे
बुद्धेः विभागः प्रदर्शितः बुद्धिः द्विविधा विद्या अविद्या इति इत्येव इत्येव वैशेषिकदर्शने विभागः प्रदर्शितः तत्र विद्या का अविद्या का इत्युक्तं विद्या चतुर्विधा अविद्यापि चतुर्विधा इति तत्र प्रदर्शनं कृतं तत्रापि चातुर्विध्यमेव अनध्यवसायः स्वप्नः इत्यादि रीत्या तत्रापि इदानीं जन्यं ज्ञानमेव स्वीकृतं बुद्धेः विभागप्रदर्शनावसरेपि जन्यं ज्ञानमेव स्वीकृतं संशय विपर्ये तर्कभेदादिति यत्र उच्यते भ्रमस्य विभागः तत्रापि जन्यं ज्ञानं स्वीकृतं प्रमा विभागः यत्र उच्यते प्रत्यक्षम् अनुमितिः उपमितिः शाब्दः इति तत्रापि अन्यत् सर्वं जन्यमेव स्वीक्रियते प्रत्यक्षमपि जन्यमेव स्वीकृत्य विभागः प्रदर्श्यते इति कृत्वा इदं सर्वं जन्यज्ञानस्यैव प्रत्यक्षत्वादिधर्माः जन्यज्ञानस्यैव भवति न तु ईश्वरस्य किञ्च ईश्वरस्य यदा स्वीकारः भवति तत्र तु तस्य यज्ञानं तच्च एकं नित्यमिति लाघवज्ञानसहकारेण स्वीक्रियते तर्हि तच्च ज्ञानं जीवज्ञानापेक्षया अत्यन्तं विलक्षणमिति स्वीक्रियते अतः तज्ज्ञानं अपरोक्षं वा परोक्षं वा न अपरोक्षं ज्ञानं परोक्षं ज्ञानमिति जीवज्ञानमेव तत्र विभज्यते तत्र ईश्वरज्ञानं नैव प्रविशति इति कृत्वा ईश्वरस्य ज्ञानं न परोक्षं नापि अपरोक्षं तदन्यदेव इति अवश्यम् अभ्युपगन्तव्यम् अत्रैव भाष्यपङ्क्तयः अपि सन्ति तदिदानीं मया नोच्यते किन्तु अन्ते एकं विषयम् उक्त्वा उपसंहरामि किमित्युक्ते तत्र न्यायभाष्ये ईश्वरस्य प्रतिपादनावसरे अन्ते किञ्चिदुक्तं किमुक्तम् इत्युक्ते सः द्रष्टा इत्युक्तम् इदमेकं तत्र पदं प्रविष्टमस्ति भाष्ये एव सः द्रष्टा इति द्रष्टा इत्युक्तं किन्तु द्रष्टा इति शब्दस्यापि तस्मिन् द्रष्टृत्वम् उपपादनीयं चेत् क्लेशेनैव उपपादनीयं प्रत्यक्षज्ञानाश्रयत्वम् इत्युक्ते कर्तृत्वं खलु वक्तव्यमस्ति तच्च कर्तृत्वं वक्तुं नाम इदानीं द्रष्टृत्वं मुख्यम् उपपादयितुं नैव शक्यते दर्शनकर्तृत्वम् इति उपपादयितुं न शक्यते त्यक्तव्यमेव तर्हि मुख्यार्थः त्यक्तव्यः प्रत्ययार्थस्तु संकोचनीयः इति वा मुख्यार्थस्तु परित्यक्तव्यः कुत्रचित् इति कृत्वा तत्रापि तादृशं विलक्षणं ज्ञानमेव विवक्षितम् इति वक्तव्यम् अतः अस्मिन् विषये व्याख्यानेषु नाम वार्तिकतात्पर्यटीकादिषु तत्र प्रत्यक्षम् इति विषये किमपि वाक्यं नोपलभ्यते द्रष्टा इत्यस्य व्याख्यानं नैव कृतं वस्तुतः वक्तव्यं चेत् इति यथा पितापत्यानाम् इत्यादिकं तत्र उक्तम् इति आगमेन इदं बोधितम् इत्यपि उक्तं तत्र अन्ते आगमप्रतिपाद्यम् इदम् इत्युक्तम् अतः अस्मिन् विषयेपि वैलक्षण्यं नाम ज्ञाने किञ्चित् वैलक्षण्यमेव विवक्षितं भाष्यकाराणामपि इति सम्पादनीयम् अतः ईश्वरज्ञानं तत् न प्रत्यक्षं नापि परोक्षं विलक्षणमेव परोक्षम् इत्यपि नोच्यते विलक्षणमेव यथा निर्विकल्पकेषु तुरीयविषयता तथा तद्वत् किञ्चित् उभय अनाक्रान्तम् एवं तर्हि प्रत्यक्षमिति कथयतां कः अभिप्रायः इत्युक्ते दर्शनान्तरवासनया एव तस्य प्रत्यक्षत्वं तैः उपपादितं वेदान्तादि एवम् इत्येव इति एतावत् तत्र उक्त्वा न तादृशं कर्तृत्वं नापेक्षते इत्येव कर्तृत्वं नाम कृतिमत्वमेव इति व्यवस्थापितमेव ज्ञानमपि विलक्षणमेव ज्ञानं स्वीक्रियते अन्येषां तु प्रत्यक्षं भवति प्रत्यक्षं सः तादृशं ज्ञानमेव सिद्ध्यति नाम अनुमानेन यदा ज्ञानं सिद्ध्यति तदानीं तादृशं विलक्षणमेव ज्ञानं सिद्ध्यति यथा अत्र नित्यत्वम् एकत्वं सिद्ध्यति तथा इति वक्तव्यम् उभयविलक्षणज्ञानवत्वेन रूपेण सा सिद्ध्यति एवं ज्ञानत्वम् अङ्गीक्रियते यतः सविषयकत्वम् अस्ति तत् सविषयकं भवति हृदये इदानीमपि न प्रविष्टमस्ति अतः पृच्छति एवम् इति इदानीं व्यवस्थाप्यते इदानीं न प्रत्यक्षत्वं नाम कथम् इदं कथं निर्णेतुं शक्यते
तर्हि अनुमानादीना अनुमित्यादीनामपि प्रत्यक्षत्वापत्तिः वक्तुं शक्यते नाम कथञ्चित् सम्बन्धः आनीयते चेत् तर्हि किम् आनीयते अर्थसन्निकर्षः इति वा जन्यता सम्बन्धेन इति तु वक्तव्यमेव खलु तदानीं सम्बन्धकोटौ वा प्रवेशनैमुक्तया रीत्या तस्य जन्यत्वं स्यात् जन्यत्वं तु प्रयोजके प्रविष्टं चेत् ईश्वरज्ञाने न भवति इति अतः विलक्षणमेव किञ्चित् ज्ञानम् अभिप्रेतम् इति एतावदुक्त्वा अत्रैव उपसंहरामि धन्यवादः ब्रह्मानन्दि अस्ति अयं संग्रहेण स्वविषयम् उपस्थापितवद्भ्यः राघवेन्द्रमहोदयेभ्यः धन्यवादाः। इदानीम् अध्यक्षवर्यान् सम्प्रार्थये आध्यक्षभाषणम् एवं स्वविचारञ्च उपस्थापयन्तु। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। एतावता त्रिभिः विद्वद्भिः स्वकीयविषयाः अत्र उपस्थापिताः। तत्र आदौ न्यायवेदान्तादिशास्त्रनदीष्णैः युवपण्डितैः वासुदेवमहोदयैः सामान्यलक्षणप्रत्यासत्तिः इति अयं विषयः अत्र उपस्थापितः। तत्र सामान्यलक्षणप्रत्यासत्तेः आवश्यकता अस्ति, अन्यथा व्याप्तिज्ञानपूर्वकम् अनुमितिः न सम्भवति इति यथा न्यायशास्त्रीयग्रन्थेषु उपपादितं तथा उपपाद्य तत्र तादृशप्रत्यासत्तेः कथं ज्ञानेन सह तज्जन्यज्ञानेन सह कथं कार्यकारणभावः एतत् सर्वं तैः सम्यक् उपपाद्य तादृशप्रत्यासत्तिं विना सामान्यलक्षणप्रत्यासत्तिं विनापि अनुमितिनिर्वाहः भवति वा। प्रत्यासत्तिः नाङ्गीक्रियते इत्युक्ते तज्जन्यं यज्ञानं तादृशं ज्ञानमपि अनङ्गीकृत्य अनुमितिस्तु उपपादयितुं शक्यते वा इत्ययमपि पक्षः तैः उपस्थापितः। विचारास्तु न पर्यवस्यन्ति। अस्मिन् परिमिते काले यथा उपपादयितुं शक्यते तथा एतैः सम्यक् उपपादितं, प्रश्नानामपि समाधानम् अत्यन्तं सम्यक् विहितम् इति तान् अभिनन्दामि। एवं तदग्रे हरिहरन् महोदयाः वेदमीमांसादि विद्यासम्पन्नाः, शास्त्रदीपिकादि बहुग्रन्थावलोकनपूर्वकं यथा भाट्टमीमांसकमते अभावस्य अतिरिक्तप्रमाणत्वं स्थापितं तथा एतैः सम्यक् निरूपितं। तत्र च इन्द्रियस्य व्यापारः अस्ति, अनुपलब्धिं नैयायिकाः अपि स्वीकुर्वन्त्येव, परन्तु अनुपलब्धिः प्रमाणं भवति वा न वा अतिरिक्तं प्रमाणं भवति वा न वा इत्येव विचारः। वस्तुतः इन्द्रियव्यापारः अधिकरणग्रहणार्थं मीमांसकानामपि अपेक्षितः। अनुपलब्धिः उभयत्र नैयायिकानां मीमांसकानां च अपेक्षिता एव अस्ति। करणं न वा इत्येव प्रतिपन्नते। अतः सामग्र्यन्तर्गतत्वेन अनुपलब्धिः अस्त्येव, किञ्च एतादृशमपि स्थलम् एतैः प्रदर्शितं शास्त्रदीपिकाद्युक्तरीत्या यत्र अभावस्य ग्रहणम् अनुमित्या कथञ्चित् उपपादयितुं शक्नुवन्ति नैयायिकाः, परन्तु तत्र व्याप्तिग्रहणादिप्रक्रिया भवति चेत् अत्यन्तं शीघ्रतया भवति इत्येव न गृह्यते। तस्मात् तादृशस्थले यदि वयं स्थूलरूपेण पश्यामः अवश्यं अनुपलब्धिः प्रमाणान्तरम् इति स्वीकर्तव्यमेव भवति, परन्तु निपुणतरं निरूपयामश्चेत् कदाचित् अनुमित्या अभावः गृह्यते इत्यपि वक्तुं शक्यते। तस्य संस्कारानुसारेण यथा वा अनुव्यवसायः भवति, शाब्दयामि इति अनुव्यवसायबलात् शब्दः इति पृथक् प्रमाणम्, एवं व्यञ्जनायाः अपि पृथक् प्रामाण्यं, तथा अनुभवः अस्ति चेत् पृथक् वृत्तित्वं तथा अनुभवः अस्ति चेत् अङ्गीक्रियते नैयायिकैः अपि, तथा नीलकण्ठप्रकाशिकायामपि उक्तम्। एवं रूपेण यदि चिन्तयामः तर्हि मया ज्ञानं तु जातं, जाते ज्ञाने कथं जातम् इति तस्य अनुभवः अन्यादृशः अस्ति चेत् तर्हि पृथक् प्रमाणम् इति स्वीकर्तुं शक्येत। एतद्विषयेपि
पूर्वोक्तरीत्या विचाराः अनन्ताः इतोपि विचारयितुं शक्यते। परिमिते काले सम्यक् विचारितम् एतेभ्यः अपि अभिनन्दनानि समर्पयामि। एवम् ईश्वरज्ञानस्य प्रत्यक्षत्वम् इति अङ्गीकृत्य लक्षणपरिवर्तनम् उचितं वा अथवा लक्षणानुसारेण ईश्वरज्ञानं प्रत्यक्षमेव नास्ति इत्येव अस्माकं ऋषीणाम् अभिप्रायो वा इत्यस्मिन् विषये विचारम् उपस्थाप्य सूत्रं लक्षणपरम् इति अत्यन्तं दृढतया स्वीकृत्य एतल्लक्षणेन न लक्ष्यं तत् न प्रत्यक्षम् इत्येव स्वीकृत्य एतैः ईश्वरज्ञानं प्रत्यक्षमेव न भवति, किन्तु प्रत्यक्षादि प्रकारेभ्यः उत्तीर्णं किञ्चित् ज्ञानं तत् इत्येवं रूपेण अस्माकं न्यायविभागस्य प्राध्यापकैः राघवेन्द्र आरोळ्यमहोदयैः न्यायवेदान्तादिशास्त्रसम्पन्नैः सम्यक् निरूपितं। तेभ्यः अपि अभिनन्दनानि। मया स्वीकृतः विषयः तृतीयविषये सन्निकृष्टः एव अस्ति। साक्षात् प्रतीतिः प्रत्यक्षम् इति प्राभाकरसम्मतं प्रत्यक्षलक्षणम् इति। तत्र साक्षात् प्रतीतिः प्रत्यक्षं मेयमातृप्रमासु सा इति तैः उच्यते। नाम प्रत्यक्षस्य लक्षणम् इन्द्रियार्थसन्निकर्षजन्यं ज्ञानम् इति स्वीकर्तुं न शक्यते इति। कुतः? प्रधानतया तेषां सिद्धान्तविरोधः भवति इति। यतः ते किं स्वीकुर्वन्ति, सर्वमपि ज्ञानम् अनुमितिर्वा भवतु, प्रत्यक्षम् इति यत् लोके प्रसिद्धं तद्वा भवतु, सर्वमपि ज्ञानं घटादिविषयम् आत्मानं ज्ञानं च स्वात्मानम् इत्यनेन ज्ञानं गृह्णन्ति, ज्ञानं च प्रकाशयति इति। तर्हि इतोपि सम्यक् वक्तव्यं चेत् यथा ह्यः मणिशास्त्रिणः निरूपितवन्तः, इदं ज्ञानं आत्मानं प्रकाशयति, स्वात्मानं प्रकाशयति, एवं रूपेण न व्यवहर्तव्यं। सः विषयः भवति चेत् तथा वक्तुं शक्यते, सः विषयः न भवति। ज्ञानमेव ज्ञाने विषयः इति न भवति, परन्तु ज्ञानं प्रकाशते इति वक्तुं शक्यते। ज्ञानम् आत्मानं प्रकाशयति इति न वदामः इति तैः उक्तं। तथा स्वीक्रियते चेदपि ज्ञानं प्रकाशते, आत्मा प्रकाशते इति तु भवत्येव। अत्र अंशत्रयेपि विषयांशे, ज्ञानांशे, आत्मांशे च ज्ञानं प्रत्यक्षमेव। सर्वमपि ज्ञानम् अनुमानादिज्ञानमपि प्रत्यक्षमेव भवति। परन्तु विषयांशे अनुमित्यादिज्ञानं परोक्षात्मकं, परन्तु प्रत्यक्षज्ञानं तु साक्षात् प्रतीतिः भवति इति। तर्हि यदि इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानं प्रत्यक्षम् इति लक्षणं कुर्मः, अनुमितेः इन्द्रियार्थसन्निकर्षोत्पन्नत्वाभावात् तत्र प्रत्यक्षलक्षणस्य अव्याप्तिः, तदपि ज्ञानम् अंशद्वये प्रत्यक्षमिष्यते, आत्मांशे स्वात्मांशे च। तस्मात् प्रत्यक्षस्य लक्षणम् एवम् उक्तम्। एवं रूपेण तस्मिन् ग्रन्थे मूलतः प्रकरणपञ्चिका आश्रिता। विषयांशेऽपि प्रत्यक्षमस्ति खलु सन्निकृष्टपक्षकस्थले। सन्निकृष्टपक्षकस्थले पर्वतयांशेऽपि प्रत्यक्षत्वमस्ति तस्य ज्ञानस्य। वह्न्यंशे इदानीं विधेयांशे सत्यम्। इदानीम् आत्मांशे स्वात्मांशे इतिवत् पर्वतांशे इत्यपि योजयितुं शक्यते खलु? शक्यते, यावत् शक्यते योजयामः। परन्तु मेयांशः सर्वोऽपि दोषापादनं न, तदपि योजयितुं शक्यते। शक्यते तथा अभिप्रायः तथैव खलु? एवं। परन्तु मेयांशः सर्वोऽपि न प्रत्यक्षः इति तावदेव निरूपणीयम्। परन्तु प्रत्यक्षज्ञानम् इति यत् प्रसिद्धमस्ति तत्र मेयांशः पूर्णतया प्रत्यक्षः भवति, तस्मिन्नपि अंशे पूर्णतया प्रत्यक्षता भवति ज्ञानस्य। तस्मात् साक्षात् प्रतीतिः प्रत्यक्षम् इत्येव लक्षणं स्वीकर्तव्यम्। अन्यान्यपि प्रत्यक्षलक्षणानि तत्र अनूद्य खण्डितानि। कल्पनापौढम् अभ्रान्तं प्रत्यक्षम् इति बौद्धानां प्रत्यक्षलक्षणमस्ति। तत्र कल्पनापौढम् अभ्रान्तं प्रत्यक्षम् इति कथनेन निर्विकल्पकस्यैव प्रत्यक्षत्वं तैः अङ्गीकृतं भवति। यतः कल्पनारहितं यद् ज्ञानं तदेव प्रत्यक्षं,
सविकल्पके तु यद् भासते तद् वस्तुतः सविकल्पकं ज्ञानं तेषां रीत्या अप्रमाणम्। कुतः? अत एव तत्र प्रत्यक्षलक्षणस्य अतिव्याप्तिर्मा भूदिति कृत्वा कल्पनापौढम् अभ्रान्तं प्रत्यक्षम् इति तैः प्रत्यक्षलक्षणं कृतम्। कुतः? द्रव्यं विहाय जातिः गुणो वा नैव प्रतीयते, तस्मात् द्रव्यात् जातिगुणयोः भेद एव नास्ति। तस्मात् तस्य वस्तुनः सत्ता एव न भवति, द्रव्यगुणयोः सत्ता एव पृथक् नास्ति। यन्नास्ति तद् भासते चेत् तद् ज्ञानं भ्रमात्मकम्। अतः तत्र प्रत्यक्षलक्षणस्य अतिव्याप्तिर्मा भूदिति कृत्वा कल्पनापौढम् अभ्रान्तं प्रत्यक्षं। तेषां दृष्ट्या निर्विकल्पकज्ञाने द्रव्यमेव भासते, तत्र विशेषणानि न भासन्ते इति। अन्ये तावत् विशेषणं भासते, सम्बन्धो भासते, परन्तु तत्र प्रकारतया भानादिकं नास्ति इति ह्यः अस्माभिः निरूपणं श्रुतम्। अन्येषां मते तथा भवति। बौद्धमते तु पृथक् तेषां द्रव्यगुणादीनां सत्ता एव नास्ति इति। परन्तु द्रव्यगुणादिकं पृथक् अस्ति इति कथम् इमे साधयन्ति? अयं घटः इति प्रतीतिः भवति, अनन्तरं घटान्तरं पश्यामः, अयम् अन्यो घटः इति। तत्र जातिः भासते, जातो अनुवृत्तिर्भासते, द्रव्ये तु भेदः भासते। द्रव्यात् पृथक् जातिः नास्ति इति चेत् अनुवृत्तिः एकत्र भासते, एकत्र व्यावृत्तिर्भासते, व्यावृत्त्यनुवृत्ति एकत्र भवितुं नार्हतः। तस्मात् द्रव्यात् जातिः भिन्ना इति अवश्यं स्वीकर्तव्यम्। तस्मात् अनुगतप्रतीतिश्च न स्यात्। अनुगतप्रतीतिश्च न स्यात्। एवं भेदप्रतीतिरेव स्यात्। समानाकारा प्रतीतिर्न स्यात्। अतः व्यावृत्त्यनुगम द्रव्ये व्यावृत्तिर्भासते, जातो अनुवृत्तिर्भासते, तस्मात् विरुद्धधर्माश्रयत्वेन एतद् द्वयं जातिः व्यक्तिः इति एतद्वयं भिन्नम् इति व्यक्तितः जातेः भेदे सिद्धे भिन्नतया प्रतीयमानजातिविशिष्टव्यक्तिग्रहः यः अस्ति सः प्रमाणमेव भवति। अविद्यमानवस्तुग्राहित्वम् इदानीं नास्ति, वस्तुनः अस्तित्वं साधितं। तस्मात् तस्यापि प्रामाण्यात् तत्र च प्रत्यक्षत्वसत्त्वात् यथा तत्र लक्षणसङ्गमनं स्यात् तथा एव लक्षणं वक्तव्यं। तस्मात् कल्पनापौढम् अभ्रान्तं प्रत्यक्षम् इति उक्तं प्रत्यक्षलक्षणम् अव्याप्तम् इति कृत्वा तदपि लक्षणं त्यज्यते। एवं वार्तिककारोक्तं प्रत्यक्षलक्षणम् इति तत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म सत्प्रत्यक्षम् इत्येवं रूपेण वृत्तिकारोक्तं प्रत्यक्षलक्षणं मीमांसकैः उपपाद्यते। तदपि अनेनैव दोषेण ग्रस्तं भवति। नाम मितिमातृमेयेषु प्रत्यक्षत्वेन सर्वमपि ज्ञानम् इष्यते। तत्र सर्वस्मिन्नपि ज्ञाने इन्द्रियार्थसन्निकर्षजन्यत्वं तु नास्ति। तस्मात् इदमपि लक्षणम् इदं पृथक् लक्षणं नास्ति, पूर्वं नैयायिकोक्तलक्षणम् इति यदुक्तं तदेव भवति। तदपि लक्षणं न समीचीनम् इत्येवम् उक्त्वा सङ्गमनीयमस्ति किम्? न इदं सूत्रं प्रत्यक्षलक्षणं नैव बोधयति। इदानीं तत्सन्निकर्षे पुरुषस्य इति वृत्तिकारेण परिवर्तनं कृतं। सत्संप्रयोगे इति सामान्यसूत्रं वर्तते। तत्र वृत्तिकारैः परिवर्तनं कृतं, तेषां व्याख्यानमेव अन्य इतोपि अत्र परिवर्तनम् इति न, तस्य निमित्तपरिष्टिः इत्यत्रैव नञमध्याहृत्य परिवर्तनं तु कर्तुमेव तैः उद्यतमस्ति इति अवगम्यते। तदस्तु, किन्तु इदानीं विद्यमानसूत्रस्य योजनं प्राभाकरेण न कर्तव्यं वा इति कर्तव्यं। तत् कथं कृत्वा प्रदर्शनीयम्? एवं कृत्वा प्रदर्शितं। तत् कथं कृतम् इत्युक्ते एतस्य सूत्रस्य तात्पर्यं तत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म सत्प्रत्यक्षम् तत् इत्यनेन यः भासते सः अर्थः। इदानीं शुक्तौ इदं रजतम् इति स्वीकुर्मः। तादृशस्थले भासमानः यः अर्थः रजतं भासते, तत्र शुक्तिसन्निकर्षः अस्ति, भासते तु रजतं, रजतत्वं भासते इति स्वीकुर्मः। तर्हि रजतत्वसन्निकर्षः नास्ति, तत्र तैः रजतत्वपर्यन्तं न गम्यते, रजतं भासते इति। तर्हि रजतसन्निकर्षस्तु नास्ति, परन्तु रजतं भासते। तर्हि यत् ज्ञानं तत्संप्रयोगजन्यं तत् तस्मिन् अंशे प्रत्यक्षम्। इदं तु रजतसन्निकर्षजन्य
जन्यं नास्ति अतः इदं ज्ञानं प्रत्यक्षं नास्ति किन्तु स्मृतिः रजतांशे स्मृतिः इति इदं वक्तुं इदं सूत्रम् अवतीर्णम् एवं रूपेण प्राभाकरैः व्याख्यातम् एवं प्रकरणपञ्चिकायाम् एतादृशं व्याख्यानम् तर्हि यस्मिन् अंशे या प्रतीतिः साक्षात् भवति सा प्रतीतिः तस्मिन् अंशे प्रत्यक्षम् इति एवं रूपेण साक्षात् प्रतीतिः प्रत्यक्षम् इति लक्षणम् उपपादितं परन्तु प्राभाकर अभिमत या भ्रम प्रक्रिया वर्तते तद् उपपादकत्वेन सूत्रं तैः आनीतम् एवम् एवं लक्षणकथनं न लक्षणकथनार्थं नास्ति इदं भाट्टमतेपि इदं सूत्रं लक्षणकथनार्थं तु नागतं तत्र भाष्यकारमतरीत्या वृत्तिकारमते एव लक्षणकथनार्थम् आगतं तन् अत्र अव्याप्तं भवति लक्षणम् इति कारणेन अनुमित्यादिष्वपि प्रत्यक्षत्वम् इष्यते अंशतः इति कृत्वा लक्षणपरत्वेन सूत्रं न व्याख्यातम् एतैः इदानीं तद्विषये प्रकरणपञ्चिकायां मूले तु तस्मिन् प्रकरणे किमपि नागतं तत्र परन्तु व्याख्यानेषु किं नाम साक्षात्वम् इति विचारः प्राप्यते तत्र साक्षात्वं जातिविशेषः भवतु इति एकं विद्यमानोपलम्बनत्वादित्यंशस्य कथं निर्वाहः कर्तव्यः भ्रमलक्षणप्रतिपादनपरेण न स तु खण्डान्तरं विद्यमानोपलम्बनत्वादिति तु खण्डान्तरं प्रत्यक्षं यत्तु तत्सन्निकर्षजन्यं नास्ति तत् तस्मिन् अंशे प्रत्यक्षं नास्ति यत्तु प्रत्यक्षं तत् धर्मे अनिमित्तम् इति अवशिष्टखण्डस्य तथैव व्याख्यानं कर्तुं शक्नुमः इदानीं साक्षात्वं किं जातिविशेषः इति एकः पक्षः परन्तु इदं दृढतया वक्तुं न शक्नुमः यतः गुणेषु जातिं न स्वीकुर्वन्ति प्राभाकराः द्रव्यमात्रवृत्तिः जातिः तस्मात् साक्षात्वं न जातिः अस्तु साक्षात्वं कश्चन अखण्डोपाधिः कश्चन धर्मः सखण्डः इति वक्तुं न शक्यते इति तथैव स्वीकर्तव्यम् इति भाति यतः सखण्डधर्मत्वम् उपपादयितुम् अतिरिक्तसाक्षात्वस्वीकारापेक्षया तत्र साक्षात्वं किं निष्ठं विषयनिष्ठं वा ज्ञाननिष्ठं वा ज्ञाननिष्ठतया एव व्याख्यानं क्रियते तदेव तदानीमेव गुणे तद् न भवति इत्युक्ते ज्ञानं गुणः खलु ज्ञानं गुणः तत्र मीमांसकास्तु ज्ञानं गुणत्वेन अङ्गीकुर्वन्ति ज्ञानं गुण एव अतः विशिष्टाद्वैते ज्ञानं द्रव्यं भवति संकोचविकासशाली द्रव्यं भवति इदानीं मीमांसकमते तु तथा नास्ति अतः ज्ञाने गुणे जातिः भवितुं नार्हति इत्यतः साक्षात्वं न जातिः अस्तु प्रत्यक्षम् इति व्यवहारप्रयोजकः कश्चन धर्मः इति स्वीकर्तव्यं भवति इदानीं केचन विकल्पाः साक्षात्वम् इत्युक्ते स्वकालिकविषयावभासित्वम् इदमहं जानामि इत्यादि स्थले तत्काले पुरतः विद्यमानं यत् इदं पदार्थः यः अस्ति तदवभासित्वं ज्ञानस्य अस्ति अतः तात्कालिकविषयावभासित्वम् इदमेव साक्षात्वम् इति वक्तुं शक्यते वा इत्युक्ते अनुमितौ तु स्वं विषयः खलु स्वकालिक इत्यत्र न ज्ञानं ज्ञानकालिकविषयावभासित्वं तत्कालिक ज्ञानकाले विषयोऽस्ति इति अनुमितौ तु भूतभविष्यदर्थविषयिणी अपि अनुमितिः भवति अन्यानि ज्ञानानि कालान्तरीयविषयावभासीनि भवन्ति तस्मात् तत्र अतिव्याप्तिः न भविष्यति इत्युक्ते वर्तमानकालिकार्थविषयिणी या अनुमितिः तत्रापि अयं धर्मः अस्ति अतिव्याप्तिः तस्मात् इदानीं यः वह्निः पर्वते वर्तते तदनुमितौ तात्कालिकविषयावभासित्वम् अस्ति इत्यतः अतिव्याप्तिः भवति तथा वक्तुं न शक्यते न स्वाभाविकं यत् तात्कालिकविषयावभासकत्वं तदेव साक्षात्वम् इति
स्वाभाविकं तर्हि स्वाभाविकत्वम् इति किम् इति वक्तव्यम्। यत्र यस्मिन् ज्ञाने विषयः हेतुः तस्मिन् ज्ञाने स्वाभाविकं तात्कालिकावभासित्वम् इति स्वीकुर्मः इति किञ्चिदुक्तम्। एवम् अङ्गीकर्तुं शक्यते। एतस्य चिदानन्दपण्डितैः विमर्शं कृत्वा खण्डनं कृतम्। अनन्तरम् अन्योपि एकः प्रकारः साक्षात्वस्य उक्तः, स्वविषयानन्तर्गतविषयान्तरज्ञान अव्यवहितत्वम् इति। इतोपि एकवारं विषयान्तरविषयकज्ञानाव्यवहितत्वम्। प्रत्यक्षे तावत् केवलं सविकल्पकज्ञानमेकं भवति। सविकल्पकज्ञानात् पूर्वं निर्विकल्पकज्ञानमेकं भवति, परन्तु निर्विकल्पकज्ञानं सविकल्पकज्ञानविषयातिरिक्तविषयकं नास्ति। परन्तु अनुमितौ साध्यभूतवन्यादिज्ञानं यदस्ति तत् धूमादिज्ञानव्यवहितमेव भवति इति। धूमज्ञानं वा व्याप्तिज्ञानं वा भवति, तदनन्तरमेव वह्निज्ञानं भवति इति कृत्वा एतादृशं साक्षात्वं प्रत्यक्षे एव भवति इति। तत्र यद्यपि एतस्यापि तैः खण्डनं कृतं, परन्तु इदं सम्यक् उपपादयितुं शक्यते इति भाति। विषयः इति न प्रयोक्तव्यं चेदपि अंशत्रये मितौ मेये मातरि च पूर्वं ज्ञानान्तरं किञ्चित् न भवति, तथापि साक्षात् प्रतीतिस्तु जायते। अतः स्वविषयानन्तर्गतविषयान्तरविषयकज्ञानान्तर अव्यवहितत्वम् इति एतादृशं साक्षात्वं वयम् उपपादयितुं शक्नुमः। अथवा साक्षात्वम् इति धर्मविशेषः, परन्तु धर्मविशेषः इति स्वीक्रियते चेत् कः क्लेशः, सोऽपि धर्मविशेषः सनिरूपकः एव भवति, ससम्बन्धिकः एव अस्ति। यतः अनुमितिः अस्मिन्नंशे साक्षात्, मिथ्यंशे मात्रंशे च साक्षात् प्रतीतिः भवति, मेयांशे तु साक्षात् प्रतीतिः न भवति इति कृत्वा जातिवत् स्वतन्त्रधर्मः स्वीकर्तुं न शक्यते। साक्षात्वं नाम स्वतन्त्रधर्मः इति तु स्वीकर्तुं न शक्यते। ससम्बन्धिकः कश्चन धर्मः साक्षात्वं नाम विशदावभासत्वम् इति वा साक्षात्वम् इति वा कश्चन धर्मः स्वीकर्तुं शक्यते। नाम इमे तु ये विकल्पाः कृताः ते सम्भवन्ति चेत् उपपाद्यन्ताम्, न सम्भवन्ति चेत् तथापि साक्षात् प्रतीतिः प्रत्यक्षम् इति लक्षणं तु साधयितुं शक्यते। साक्षात्वं नाम धर्मविशेषः इति स्वीकृत्य इत्येवं प्राभाकराणाम् अभिप्रायः। अत एव साक्षात्वपरिष्कारे प्राचीनानां तावत् नैर्भर्यं न दृश्यते। साक्षात्वम् इति प्रत्यक्षत्वप्रयोजकः धर्मविशेषः इत्येव पङ्क्तिः अस्ति। अनन्तरं किं वक्तुं शक्यते वा इति विकल्पाः कृताः, ते विकल्पाः क्वचित् खण्डिताः, ते समर्थयितुं शक्यन्ते चेत् समीचीनं, परन्तु न सम्भवति चेदपि साक्षात् प्रतीतिः इति साक्षात्वं नाम धर्मं स्वीकृत्य उपपादयितुं शक्यते इति। एवं यथाभानं प्रकरणपञ्चिकादिग्रन्थावलोकनपूर्वकम् अत्र प्राभाकरसम्मतं प्रत्यक्षलक्षणं निरूपितम्। एतावता मदीयां वाचम् उपसंहरामि। एतावत्पर्यन्तम् अध्यक्षभणित्या सह स्वविषयम् उपस्थापितवद्भ्यः मीमांसा विद्याशाखा सह प्राध्यापकेभ्यः आचार्य श्री वेङ्कटेश ताताचार्यवर्येभ्यः प्रणतिपुरस्सरं धन्यवादान् समर्पयामि। तान् सभाजयन्तु इति श्यामसुन्दरवर्यान् प्रार्थये। एवं सुदूरात् चेन्नैनगरात् समागताः सन्ति डाक्टर् वासुदेवन् महोदयाः। इमेपि वेदान्तन्यायादिषु निष्णाताः, तानपि सभाजयन्तु इति अध्यक्षवर्यान् सम्प्रार्थये। इमे च वेदान्तन्याययोः तेनालीपरीक्षां समापितवन्तः। इदानीं तत्रैव विद्यालये न्यायविभागे प्राध्यापकत्वेन कार्यं कुर्वाणः सन्ति।
एवं हरिहरन् महोदयाः चेन्नैनगरात् समागताः, तेभ्यः अपि धन्यवादाः समर्प्यन्ते। तानपि अस्मिन् सन्दर्भे सभाजयन्तु इति अध्यक्षवर्यान् सम्प्रार्थये। एवम् अस्माकं न्यायविद्याशाखा प्राध्यापकाः भवन्ति डाक्टर् राघवेन्द्र आरोळि महोदयाः, तानपि सम्मानयन्तु इति अध्यक्षवर्यान् सम्प्रार्थये। एवं सर्वेभ्यः पुनरेकवारं धन्यवादं समर्प्य इदं सत्रम् अत्रैव समाप्तिमेति। अग्रिमं सत्रं 5 निमेषाभ्यन्तरे आरभ्यते।